मम दोषाः क्षन्तव्याः इति निवेद्य सर्वस्यापि वेदान्तसम्प्रदायस्य समानो विषयः यतः साक्षात् सूत्रकारे एव परमाणुकारणवादौ वैशेषिकानां प्रक्रियाखण्डनपूर्वकं सूत्रकारः खण्डयितुम् इच्छति इति ज्ञायते वेदान्तसूत्रकारः. तस्मात् अद्वैतसम्प्रदाये वा द्वैतसम्प्रदाये विशिष्टाद्वैतसम्प्रदाये सर्वत्रापि परमाणुकारणवादस्तु परमाणूनां जगत्कारणत्वम् इति पक्षस्तु न आद्रियते इति वयम् अवगच्छामः. इदानीञ्च मठाधीशाः वर्तन्ते इति कृत्वा तेषाम् आध्यक्ष्ये तेषामेव सम्प्रदायम् अनुरुध्य ये कृतभूरिपरिश्रमाः भवन्ति विद्वांसः नानाशास्त्र शास्त्रेषु निष्णाताः व्याकरणन्यायशास्त्राणि अधीत्य द्वैतवेदान्तशास्त्रं कृत्स्नं साधितवन्तः प्राचार्यैरुक्तरीत्या मीमांसामपि साधितवन्तः तादृशाः विद्वद्वराः अस्माभिः आमन्त्रिताः. ते च अस्माकम् आमन्त्रणम् अङ्गीकृत्य समागतास्सन्ति. एवमेव भट्टाचार्यास्तु पूर्वमेव अस्माकं परिचिताः. ते अत्यन्तं स्नेहेन इति वक्तव्यं. तेऽपि समागतास्सन्ति. गुरवश्च साक्षीभूताः गुरुचरणाः वर्तन्ते एव. एवं विधे अस्मिन् सन्दर्भे इदानीं वक्तव्यं नान्यद्यचित् वर्तते इति इदम् अधिकरणं महद्दीर्घवद्वा ह्रस्वपरिमण्डलाभ्याम् इति अधिकरणं यदि सम्भवति तर्हि अग्रेपि परमाणुकारणवादस्य निराकरणाय अन्यदधिकरणम् एतान् विषयान् अवलम्ब्य ते द्वैतग्रन्थेषु विद्यमानान् विषयान् उपस्थापयन्तः इति अतिथिवर्यान् सम्प्रार्थयामहे. श्रीचरणाः
तेषां सविधे साष्टाङ्ग प्रणामपदस्सरम् अनुज्ञां स्वीकृत्य मदीयं किञ्चित् वचनं प्रस्तोतुमिच्छामि. तथा त्रिंशतिवर्षेभ्यः पूर्वं यदा अहम् अनुवादं कर्तुम् आरब्धवान् तदा यादृशरीत्या मयि प्रीतिविशेषं कृतवन्तः ते साक्षीभूताः हरिदासाचार्याः अत्र सन्ति. तथा दूरस्थे मयि वात्सल्येन मीमांसापरिचयं कारितवन्तः शिष्यद्वारा तेपि अत्र साक्षीभूतास्सन्ति. उभयोः वृद्धयोः विदुषोः अभिवन्दनं समर्प्य सर्वेभ्यः अत्र उपस्थितेभ्यः युगद्वयेभ्यः तथा माम् अत्र समाहूय धन्यं कृतवन्तः प्रांशुपालाः त्रिचतुर्वारं तेषां सविधे व्याकरणविषये अहं परिचयं समाप्तवान् अस्मि. तेभ्यः अपि अहं आर्तज्ञं समर्प्य सर्वेभ्यः विद्यारसिकेभ्यः अभिनन्दनं समर्प्य मदीय किञ्चित् वचो विहारं श्रीचरणानां तथा परिवायुगुरूणां सन्निधाने समर्पयितुं प्रयत्नं करोमि. श्रीगुरुभ्यो नमः. आपादमूलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्धन्ति च मनोरथाः. विद्रोहवारणं सत्याशेषविश्वस्य कारणं करुणासिन्धुमानन्दतीर्थबन्धुं हरिं भजे. निर्दिष्टः विषयः महद्दीर्घाकरणम् इति. ओं महद्दीर्घवद्वा ह्रस्वपरिमण्डलाभ्याम् ओम् इति इदं सूत्रमधिकृत्य विचारः अत्र मया प्रस्तोतव्यः वर्तते. इदञ्च सूत्रं ब्रह्मसूत्रे द्वितीयाध्याये द्वितीयपादे एकादशं सप्तसूत्रात्मके वैशेषिकाधिकरणे आद्यं सूत्रमिति द्वैतसिद्धान्तः. अध्यायपादसङ्गतयः प्रथमं ज्ञातव्याः. तत्र द्वितीयाध्यायस्य अविरोधाध्याये इति सम्पत्तिपत्तिरस्ति. प्रथमाध्याये प्रतिपादिताः ये विषयाः तत्र ये विरोधाः समुपस्थिताः भवेयुः तत्परिहारार्थं द्वितीयाध्यायः. तत्रापि विभागः वर्तते द्वितीयपादस्य समयविरोधपरिहारार्थम् तेषां समयानां विरोधः परिहर्तव्यः. तत्र एवं सङ्गतिः स्वीकृता अस्ति. अथातो ब्रह्मजिज्ञासा इति प्रथमाध्याये प्रथमसूत्रे अनन्तगुणपूर्णस्य ब्रह्मणः जिज्ञासा कर्तव्या इति प्रतिपादितं वर्तते. अनन्तगुणपरिपूर्णत्वस्य समर्थनार्थमेव समन्वयाध्यायः सर्वशब्दसमन्वयविधया तत्र स्वीकृतः अस्ति. एवञ्च जिज्ञासा आरम्भ उपयोगितया आवश्यकः विषयः अनन्तगुणपरिपूर्णत्वविषयः. तादृशस्य अनन्तगुणपूर्णत्वस्य ईश्वरनिष्ठस्य अनन्तगुणपूर्णत्वस्य विरोधः वैशेषिकादिमतेन प्रसक्तः वर्तते इति कृत्वा तादृशविरोधपरिहारार्थम् इदमधिकरणम् आरभ्यते इति तत्र अविरोधाध्यायसङ्गतिः. कथं विरोध
अनुरोधः इति किञ्चित् अत्र निरूपणीयं भवति. कुतः वैशेषिकादयः ईश्वरस्य अष्टौ गुणान् स्वीकुर्वन्ति, त्रयः विशेषगुणाः, पञ्च सामान्यगुणाः. नित्यज्ञानप्रयत्नेच्छं संख्यात्यैरपि पञ्चभिः युक्तमीशं वदन्तोऽन्ये इति अनुव्याख्यायां सङ्ग्रहः प्रदर्शितः. तथा च बुद्धिसुखदुःखेच्छाक्लेशप्रयत्नधर्माधर्मभावनासु आत्मनिष्ठगुणेषु त्रयः ईश्वरे स्वीकृताः. ज्ञानम् इच्छा प्रयत्नः. केवलम् एतत्त्रयं स्वीकृतमिति न, नित्यत्वमपि तत्र अधिकं स्वीकृतमस्ति. अतः आचार्यैः सङ्ग्रहवेलायां नित्यज्ञानप्रयत्नेच्छम् इत्युक्तम्. इतरेषु आत्मसु स्वीकृतानां षण्णां गुणानां वर्जनम् ईश्वरे कुतः क्रियते इति बीजप्रदर्शनार्थमपि नित्यपदं प्रयुक्तम्. ज्ञानस्य नित्यत्वं, याथार्थ्यम् एवम् अयथार्थज्ञानप्रयुक्तमोहाभावः, तत्प्रयुक्तद्वेषाभावः, तत्प्रयुक्तधर्माधर्मादि प्रयुक्तसुखाद्यभावः इत्येवं कृत्वा नित्यज्ञानप्रयत्नेच्छम् इति कथनादेव ईश्वरे इतरात्मनिष्ठानां षण्णां गुणानाम् आवश्यकता न भवति. सङ्ख्यापरिमाणसंयोगविभागपृथक्त्वरूपपञ्चकं सामान्यगुणपञ्चकं तत् स्वीक्रियते इति कृत्वा अष्टौ गुणाः ईश्वरे स्वीकृताः वैशेषिकादिमते. अनन्तगुणवत्त्वं स्वीक्रियते सिद्धान्ते. ईश्वरः अनन्तगुणः इति सिद्धान्तस्य ईश्वरः अष्टगुणवान् इति समयः विरोधि वर्तते इति कृत्वा तद्विरोधपरिहारार्थं तत्समयस्य विरासः इदानीं प्रसक्तः भवति. ननु शते पञ्चाशन्यायेन विचारं कुर्मश्चेत् यथा शतमस्ति चेत् पञ्चाशतं पञ्चाशदस्ति इति अन्येन केन चिन्त्यते चेत् न विरोधः. विरोधः कदा भवति? तत्र किमपि न स्वीक्रियते इति उच्यते चेत् तदानीं विरोधः स्यात्. तथा स्थितिः अनन्तगुण जन्मादिकारणत्वरूपं न ततः अतिरिक्तम् यज्जन्मात्मकम् अनन्तगुणवत्त्वं स्वीकृतं तस्य विरोधः वैशेषिकसमये नास्ति एव. वैशेषिकसमये यद्भवद्भि स्वीकृतं तन्न स्वीक्रियते इति यदि उच्यते तदानीं विरोधः स्यात्. विशेषः स्वीकृतः तस्य विषये वैशेषिकाः न विवादं कुर्वन्ति. सर्वनिमित्तकारणत्ववादिनः वैशेषिकाः अनन्तगुणवत् जगज्जन्मादिकारणत्वं यदि उच्यते चेत् तर्हि ते स्वीकुर्वन्ति एव, विरोधस्य वार्ता एव नास्ति. कथम् अनन्तगुणवत्त्वस्य समर्थनार्थं तद्विरोधपरिहारार्थं वैशेषिकसमयनिरासः प्रसक्तः भवेत् भवतां दृष्ट्या विचारः. एवम् अत्र एका शङ्का. अन्या च साक्षात् यत्र विरोधपरिहारार्थं शङ्का कर्तव्या. बुद्धिसु
سُكَ دُكْخَ إِچْحَا دْوَيْشَ پْرَيَتْتِيشُ دُكْخَمْ دْوَيْشَهَا مُوحَهَا دْحَرْمَا دْحَرْمَا دِكَمْتُ إِشْوَرَي نَيْوَا أَوْشْرَ نَيْوَا أُبْحَابْحْيَامْ پْرَسَجَّدِ أُبْحَيَوْ مَدْ يَوْرْبِ تَتْرَ وِچَارُ نَاسْتِ سُكَ مَاتْرَمْ تَتْرَ وِوَادَ كْرَسْتَمْ بَرْتُ سُكَمَسْتِ إِذِ إِشْوَرَي سُكَمَسْتِ إِذِ سُوِكُرْوَنْتِ دَيْتَ سِدْحَانْتِ سُكَرُوْبَتْتَمْ سُكِتْتَمْ دَيَمْ سُوِكُرْوَنْتِ پَرَتْتُ وَيْشَيْشِكَانَامْ نَيَتُ تَنْ نَاسْتِ إِذِ كَرْتْوَا تَعَوَنْ مَاتْرَ وِبَادَحَا بَوَيْتْ إِيَوَنْچَ آنَنْدَمَيَوْ بْحْيَاسَاتْ إِتْيَادِ سُوْتْرَ پُرَسَّرَمْ يَدَ آنَنْدَمَيَتْوَمْ بْرَمْمَنَهَا سُوِكِرْتَمْ تَدْوِرَوْثَ پَرِحَارَارْتَمْ ವೈಶೇಷಿಕ ಸಮಯಾರಂಭ ವಿರೋಧ ಸಮಯ ನಿರಾಸಸ್ಯ ಆರಂಭ ಕರ್ತವ್ಯಃ ಇತಿ ಯದಿ ಉಚ್ಯತೆ ಚೇತ್ ತತ್ ಸಂಗತಂ ಸ್ಯಾತ್ ತದ್ವಿಹಾಯ ಅನಂತ ಗುಣ ಪೂರ್ಣತ್ವಸ್ಯ ವಿರೋಧ ಪರಿಹಾರಾರ್ಥಂ ವೈಶೇಷಿಕ ಸಮಯ ನಿರಾಸಃ ಅವಶ್ಯಕಃ ವರ್ತತೆ ಇತಿ ಸಂಗತಿ ಪ್ರದಾನಂ ಕಥಂ ಯುಜ್ಯತೆ ಇತಿ ಅತ್ರ ಸಿದ್ಧಾಂತಸ್ಯ ಆಶಯಃ ಕಥಂ ಸ್ವೀಕರ್ತವ್ಯಃ ಇತಿ ಜಿಜ್ಞಾಸಾನುಸಾರೇಣ ಇಯಂ ಶಂಕಾ ಅತ್ರ ಉಪಸ್ಥಾಪ್ಯತೆ ಕೇವಲಂ ಶ್ರೀಮದಾಚಾರ್ಯಾಃ ನಿತ್ಯಜ್ಞಾನ ಪ್ರಯತ್ನೇಚ್ಛಂ ಸಂಖ್ಯಾತ್ಯೈರಪಿ ಪಂಚಭಿಃ ಯುಕ್ತಮೀಶಂ ವದಂತೋನ್ಯೇ ಇತಿ ಅನ್ಯಾಖ್ಯಾಯಾಂ ಏತದ್ ಅಧಿಕರಣಾರಂಭೇ ಯಾದೃಶಂ ಶಬ್ದಂ ಪ್ರಯುಕ್ತವಂತಃ ತತ್ರ ವ್ಯಾಖ್ಯಾನಂ ಕುರ್ವಂತಿ ಸುಧಾಕಾರಾಃ ಸಾವಧಾರಣಮೇತತ್ ಸಾವಧಾರಣಂ ನಾಮ ನಿತ್ಯಜ್ಞಾನ ಪ್ರಯತ್ನೇಚ್ಛಂ ಸಂಖ್ಯಾತ್ಯೈರಪಿ ಪಂಚಭಿಃ ಯುಕ್ತಂ ಕೇವಲಂ ಏತದ್ ಅಷ್ಟಗುಣೈಃ ಯುಕ್ತಂ ವದಂತಿ ಸಾವಧಾರಣಮೇತತ್ ತೇನ ತತ್ರ ವ್ಯಾಖ್ಯಾಸು ಇದಂ ಉಕ್ತಮೇವ ಮಯಾ ಅತ್ರ ಪ್ರಸ್ತೂಯತೆ ಸಾವಧಾರಣಂ ಇತಿ ಕಥನಾತ್ ಏತದ್ ಅತಿರಿಕ್ತಂ ನ ಸ್ವೀಕುರ್ವಂತಿ ಏತದ್ ಅತಿರಿಕ್ತಂ ಕಿಂ ನ ಸ್ವೀಕುರ್ವಂತಿ ಗುಣತ್ವೇನ ಸಂಪ್ರತಿಪನ್ನೇಷು ಚತುರ್ವಿಂಶತಿ ಗುಣೇಶು ಏತದ್ ಅತಿರಿಕ್ತಂ ಯದ್ಯದ್ ವರ್ತತೆ ತನ್ನ ಸ್ವೀಕುರ್ವಂತಿ ತತ್ರ ವಿಚಾರ ಸುಖ ವಿಷಯೇತು ವಿಪ್ರತಿಪತ್ತಿರಸ್ತಿ ಇತಿ ತತ್ರ ವಕ್ತವ್ಯಂ ನಾಸ್ತ್ಯೇವ ತತ್ರಾಪಿ ಸುಖ ವಿಷಯೇ ಜನ್ಯ ಸುಖಂ ಏವ ಕೇವಲಂ ಸ್ವೀಕ್ರಿಯತೆ ಗುಣತ್ವೇನ ನಿತ್ಯ ಸುಖಂ ಗುಣಾತ್ಮಕಂ ಇತಿ ನೈವ ಸ್ವೀಕೃತಂ ಇತಿ ಅನ್ಯಃ ವಿಷಯ ಅಸ್ತಿ ಅಸ್ತು ನಾಮ ತತ್ ಪರಂತು ರೂಪಾದಯಃ ಯೇ ಗುಣಾಃ ಸ್ವೀಕೃತಾಃ ತೇಷಾಮಪಿ ಈಶ್ವರೇ ವರ್ಜನಂ ವೈಶೇಷಿಕ ಸಮಯೇ ಸ್ವೀಕೃತಮಸ್ತಿ ಇತಿ ಸಾವಧಾರಣಮೇತತ ಇತ್ಯನೇನ ಜ್ಞಾಪಿತಂ ಭವತಿ ತೇನ ಕಿಂ ಪ್ರಕೃತಿ ರೂಪೋಪನ್ಯಾಸಾಚ ಇತಿ ಸೂತ್ರೇ ಪ್ರಥಮಾಧ್ಯಾಯೇ ಯದಾ ಪಶ್ಯ ಪಶ್ಯತೆ ರುಕ್ಮವರ್ಣಂ ಕರ್ತಾರಮೀಶಂ ಪುರುಷಂ ಬ್ರಹ್ಮಯೋನಿಂ ಇತಿ ಶ್ರುತಿಮುದಾಹೃತ್ಯ ಸಿದ್ಧಾಂತೆ ರೂಪಂ ಸ್ವೀಕೃತಂ ವರ್ತತೆ ಈಶ್ವರೇ ಸಂಭೋಗ ಪ್ರಾಪ್ತಿರಿತಿ ಚೇನ್ನ ವೈಶೇಷ್ಯಾತ್ ಇತಿ ಸೂತ್ರೇ ಏಕ ಶರೀರಸ್ಥಯೋ ಜೀವಾತ್ಮ ಪರಮಾತ್ಮನೋ ಏಕಸ್ಯ ದುಃಖಾದಿ ಭೋಗಃ ಈಶ್ವರಸ್ಯ ತು ನ ಇತಿ ಕಥಂ ವ್ಯವಸ್ಥಾಪ್ಯತೆ ಇತಿ ಶಂಕಾಯಾಂ ವೈಶೇಷ್ಯಾತ್ ಶಕ್ತಿ ವಿಶೇಷಃ ಸ್ವೀಕ್ರಿಯತೆ ಈಶ್ವರೇ ಇತಿ ತತ್ರ ಸ್ಥಿತಿ ಏವಂ ಬಹುಶು ಸೂತ್ರೇಷು ರೂಪಾದಿ ಗುಣಾನಾಂ ಶಕ್ತ್ಯಾದಿ ಗುಣಾನಾಂ ಕೇವಲಂ ಜಗಜ್ಜನ್ಮಾದಿ ಕಾರಣತ್ವ ಮಾತ್ರಂ ನ ಅತ್ರ ಪ್ರಥಮಾಧ್ಯಾಯೇ ಪ್ರತಿಪಾದಿತಂ ಬಹೂನಾಂ ಏತಾದೃಶಾನಾಂ ಗುಣಾನಾಂ ವಿಷಯೇ ವಿರೋಧಃ ಭವತಿ ವೈಶೇಷಿಕ ಸಮಯೇನ ಅತಃ ಮಯ ಸಂಪೂರ್ಯತೆ ಮಯ ಸಂಪೂರ್ಯತೆ ಅವಶ್ಯಂ ಭವತಾಂ ವಿಚಾರಂ ಸ್ವೀಕರ್ತುಮೇವ ಅಹಂ ಆಗತೋಸ್ಮಿ ಏವಂಚ ವೈಶೇಷಿಕ ಅಭ್ಯುಪಗತೇಷು ಚತುರ್ವಿಂಶತಿ ಗುಣೇಷ್ವಪಿ ರೂಪಾದಿ ಗುಣಾನಾಮಪಿ ವಿರೋಧಃ ವರ್ತತೆ ರೂಪಾದಿ ಗುಣ ವಿಷಯೇಪಿ ವಿರೋಧಃ ವರ್ತತೆ ಸುಖಮಾತ್ರೇ ವಿರೋಧಃ ನಾಸ್ತಿ ಅತಃ ಆನಂದ ಮಾತ್ರೇ ಅವಿರೋಧ ಸಂಪಾದನಾರ್ಥಂ ಪ್ರಯತ್ನ ಕರ್ತವ್ಯೇತಿ ನಿರ್ಬಂಧಃ ನೈವ ಭವತ್ಯ ಏವಂಚ ಗುಣತ್ವೇನ ಅವಿ ನ ಗುಣತ್ವೇನ ಇತಿ ಕಿಂ ಪದಾರ್ಥತ್ವೇನೇವ ನ ಸ್ವೀಕೃತಂ ಶಕ್ತ್ಯಾದಿಕಂ ತದ್ವಿಷಯೇಪಿ ವಿವಾದಃ ಭವತಿ ಗುಣತ್ವೇನ ಸ್ವೀಕೃತೇಷು ರೂಪಾದಿಷ್ವಪಿ ವಿವಾದಃ ವರ್ತತೆ
एवं सुखादिपय सुखविषयक विवादः वर्तते बहुषु स्थलेषु विवादः यदा अनन्तगुणेषु एते सर्वे प्रविष्टाः तदानीं पृथक् पृथक् एकैकगुणं स्वीकृत्य एतद्विरोधपरिहारार्थम् एतद्विरोधपरिहारार्थम् एवं रीत्या कथनापेक्षया यदा अनन्तगुणवन्तम् ईश्वरं द्वैतसिद्धान्ते स्वीकुर्वन्ति तस्य विरोधः एकगुणविरोधे सत्यपि भवति तदा तद्घटकेषु बहुगुणेषु विप्रतिपन्नेषु सत्स्वपि भवत्येव अतः साक्षादेव अनन्तगुणवत्त्वस्य विषये विरोधः तत्र प्रसज्यते इति कृत्वा तादृशविरोधपरिहारार्थम् इदमधिकरणमारभ्यते इति वैशेषिकाधिकरणस्य अध्यायसङ्गतिः प्रतिपादिता भवति कथयति अनन्तगुणपरिपूर्णत्वं जगत्कारणत्वादयोगं पारिभाषिकम् इति मध्ये उक्तं पूर्वपक्षभिप्रायम् उक्तं वा अथवा सिद्धान्ते रचयित अभिमतं वा इति यतः जगत्कारणत्वादयोगं चेत् तत् वैशेषिका स्वीकुर्वन्ति वा विरोधो नास्ति तद्विषये विरोधो नास्ति गुणत्वं सिद्धान्ते उत्कर्षप्रयोजकधर्मत्वम् इति न वैशेषिकमतवत् गुणत्वम् एतावत् मात्रम् इति विचारः अतः तद्विषये विरोधः नास्ति चेत् तत्र शङ्का नास्ति पारिभाषिकं स्वीकृतं अनन्तगुणपरिपूर्णत्वम् इत्यस्य अनन्तकारणत्वरूपम् इत्येवं कथने न न तथा नास्ति जगत्कारणत्वं तत्र घटकम् एकं तावत् मात्रं पूर्वपक्षदशायां तथा परिवर्तनं जगत्कारणत्वरूपं तच्च ते स्वीकुर्वन्ति एव पारिभाषिकं स्वीक्रियते तथा तत्र अनन्तगुणपरिपूर्णत्वं किं रूपं घटकारणत्वं अनन्तपदार्थकारणत्वम् अनन्तगुणाः अनन्तपदार्थाः सन्ति अनन्तपदार्थानां कारणत्वम् इति तत्तत् कारणत्वम् एकैको गुणः एवं रीत्या अनन्तगुणाः भवन्ति परन्तु आनन्दादीनामपि अनन्तगुणेषु अपेक्षते एवम् अपेक्षते न भवत्येव नेष्यते एव तावदेव विचारः एवं रूपादिविषये साक्षादेव विरोधः तत्र दृश्यते एव तस्मात् तत्र सम्भोगप्राप्तिरिति चेत् वैशेष्यात् इति सूत्रे वैशेष्यादित्यनेन शक्तिविशेषः भगवति स्वीकृतः शक्तिविशेषः वर्तते एकस्मिन्नेव शरीरे जीवः आत्मा परमात्मा उभयं तिष्ठति तथापि जीवस्य दुःखादिभोगः भवति ईश्वरस्य तु न भवति इति कथम् एवञ्च शक्तिविशेषः शक्तिरेव न स्वीक्रियते इत्यत्रापि विरोधः वर्तते एवञ्च आहत्य पृथक् पृथक् शक्तिविषये विरोधः आनन्दे विरोधः रूपे विरोधः एवं रीत्या तत्र तत्र विरोधस्य चिन्तां विहाय तत्त्वप्रकाशिकायां तत्र अनन्तगुणपूर्णत्वं यत् स्वीकृतं तत्र विरोधः अपरञ्च इदानीं प्रत्येकस्यापि गुणस्य अनन्तत्वम् इत्यपि सिद्धान्तः ज्ञानस्यापि अनन्तत्वम् आनन्दस्यापि अनन्तत्वम् इति गुणाः अनन्ताः गुणेष्वपि आनन्त्यं तत्र पृथक् पृथक् गुणस्यापि आनन्त्यम् इति सिद्धान्ते विचारः वर्तते अनन्तत्वं विशेष असङ्ख्येयत्वम् असङ्ख्येयत्वं रूपम् एवं देशकालादिषु व्याप्तत्वरूपम् अवधिरहितत्वरूपं त्रिविधं स्वीक्रियते एवञ्च पृथक् पृथक् गुणविषयेपि अनन्तगुणवत्त्वं यदुच्यते अखण्डगुणवादिना विरोधः क्रियते एव अत एव नित्यम् इत्यस्य अखण्डम् इत्यपि व्याख्यानं कृतं सन्ति असङ्ख्या अथवा असङ्ख्याकगुणवत्त्वम् एतावत् मात्रम् अनन्तत्वम् इत्युच्येत घटस्य तत्र गुणपदेन धर्मः स्वीक्रियते वा उत्कर्षप्रयोजकधर्मः स्वीक्रियते वा इति विचारः कर्तव्यः सिद्धान्ते तु यादृशधर्मं दृष्ट्वा वयं भक्तिं कुर्मः सः अत्र गुणत्वेन स्वीकुर्मः
घटे तथा स्थितिर्नास्ति अनन्तांशाः सर्वत्र स्वीक्रियन्ते परन्तु अनन्तगुणवत्त्वम् इति न स्वीक्रियते तस्य पदार्थस्य उत्कृष्टं प्रति उत्कृष्टत्वव्यवहारप्रयोजकीभूताः अनन्तधर्माः कुत्र वर्तन्ते निरवधिक उत्कृष्टत्वप्रयोजकधर्माः इति उच्यते एवम् इदानीम् अध्यायसङ्गतिविषये विचारः कृतः तदर्थं वैशेषिक इदानीं पादसङ्गतिः समयनिरासः वर्तते इति स्पष्टः युक्तनिषेधाच्च असमञ्जसम् इति पूर्वसूत्रे निरीश्वरवादस्य प्रमाणेन विप्रतिषेधः वर्तते इति यः विचारः कृतः सेश्वरवादिनां वैशेषिकानां तन्नसम्भवति इति प्रत्युत्थानात् आनन्तर्यसङ्गतिः वर्तते इति कृत्वा इदानीम् अध्यायपादपूर्वाधिकरणसङ्गतयः सम्पन्नाः केवलम् इदानीं महद्दीर्घवद्वा ह्रस्वपरिमण्डलाभ्याम् इति सूत्रविषये वक्तव्यं भवति इति अहं प्रयत्नं करोमि इदञ्च सूत्रं शब्दसूत्रात्मके वैशेषिकाधिकरणे आद्यं सूत्रमिति द्वैतसिद्धान्तः पृथक् अधिकरणात्मकम् इति न स्वीक्रियते पृथक् अधिकरणस्वरूपम् इति न स्वीक्रियते तत्र किञ्चित् विचारं कर्तुम् इच्छामि कुतः इदं सूत्रं सप्तसूत्रे सप्तसूत्रात्मक अधिकरणस्य आद्यं सूत्रमिति स्वीक्रियते इति विचारे समयपादे अधिकरणप्रभेदः समयनिरासानुसारेण कर्तव्यः वर्तते एवञ्च अत्र निरस्यमानसमयस्य सप्तेषु सूत्रेषु एकत्वात् तदनुसारेण अस्मिन् सूत्रे वैशेषिकसमयस्य निरासः क्रियते इति कृत्वा इदं सूत्रं सप्तसूत्रात्मकस्य अधिकरणस्य प्रथमं भवितुं युक्तम् इति तत्र विचारः प्रवक्तव्यः तत्र सप्तसूत्रात्मकस्य अधिकरणस्य यदि इदम् आद्यं सूत्रम् इदं न वैशेषिकमतनिरासार्थं प्रवृत्तं स्यात् तर्हि अन्यमतनिरासार्थं प्रवृत्तं स्यात् अथवा अन्य विषयप्रतिपादनार्थं प्रवृत्तं स्यात् यदि अन्यसमयनिरासार्थं प्रवृत्तं स्यात् भवत्येव तदानीम् अधिकरणान्तरत्वम् अस्य सूत्रस्य यदि तावत् इदं सूत्रं न अन्यसमयनिरासार्थं प्रवृत्तं किन्तु अन्यविषयसमर्थनार्थं स्व अपेक्षितसिद्ध्यादिकं कर्तुं प्रवृत्तम् इति स्वीक्रियते तदानीं समयपादघटक अधिकरणान्तरत्वं न निर्वहति अधिकरणान्तरत्वं निर्वहेर्नाम परन्तु समयपादघटकतया अधिकरणान्तरत्वं यत् अत्र अन्येषु समये अन्येषु अधिकरणेषु व्यवस्थाप्यते तत् न निर्वहति इति कृत्वा सिद्धान्ते अस्य समयपादान्तर्भावार्थम् अवश्यं समयनिरासकत्वं स्वीकर्तव्यमेव यदा समयनिरासकत्वं स्वीक्रियते तदानीं तु अन्यसमयनिरासकत्वं नास्ति इति च सम्प्रतिपन्नं तथा च वैशेषिकसमयनिरासकत्वात् एककार्यकारित्वात् अस्य सूत्रस्य पृथगधिकरणत्वम् इति स्वीकर्तुं न शक्यते इति कृत्वा सप्तसूत्रात्मकस्य अस्य अधिकरणस्य इदमाद्यं सूत्रं भवति तत्र सप्तसूत्रेषु विवेकः प्रथमसूत्रत्रयेण कारणत्रयस्य विमर्शः कृतः वर्तते असमवायिकारणविमर्शार्थं प्रथमं सूत्रम् अनन्तरं निमित्तकारणविमर्शार्थम् अनन्तरं समवायकारणविमर्शार्थम् इति कारणत्रयविमर्शः क्रियते सूत्रत्रयेण चतुर्थेन तु प्रलयविमर्शः कृतः वर्तते परमाणोः नित्यत्वं वा अनित्यत्वं वा इति विकल्पं कृत्वा उभयथापि उपपादनं वैशेषिकसमये कर्तुं न शक्यते इति पञ्चमषष्ठाभ्यां मिलित्वा वैशेषिकसमयस्य असामञ्जस्यं वर्तते इति निगमनं क्रियते अन्ते सूत्रे इति द्वैतसिद्धान्तरीत्या सूत्रसप्तकस्य विषयविवेकः प्रथमसूत्रे इदानीं महद्दीर्घवद्वा ह्रस्वपरिमण्डलाभ्याम् इति प्रथमसूत्रे विचारः अस्मिन् सूत्रे असमवायकारणप्रक्रियाविषये तन्मतस्य निरासः वर्तते इति स्थितिः कस्य विषयस्य असमवायकारणविषये तन्मतप्रक्रिया निरासः क्रियते इति अत्र इदानीं विचारः
तत्र भाष्यकारैः प्रतिपादितं वर्तते महद्दीर्घवद्वारस्य परिमण्डलाभ्याम् इत्यस्य अर्थः यथा महत्वात् दीर्घत्वाच्च कार्यम् उत्पद्यते तथा ह्रस्वत्वात् पारिमाण्डल्याच्च कार्यम् उत्पद्येत विशेषाभावात् अन्यथा एतयोरपि न स्यात् इति भाष्यकाराणां वाक्यम् इदं प्रथमतः मनसि निधाय अग्रे गम्यते चेत् अनन्तरं विचारस्य सुष्ठु तत्र मार्गः कः इति ज्ञातुं शक्यते तत्र भाष्यकाराणां गाम्भीर्यं महदिति जानन्त्येव महत्वात् दीर्घत्वाच्च यथा कार्यमुत्पद्यते इति आचार्याः निरूपितवन्तः एतत् विमर्शः अयं विमर्शः वैशेषिकमते क्रियते चेत् प्रथमतः वैशेषिकसमयस्य कश्चन परिचयः एतदर्थं स्वीकर्तव्यः तद् आचार्यैः कृतं वर्तते तत्र कारणस्थाः गुणाः सर्वे समवायन्यकारणम् इति स्वीक्रियते सामान्यतः कार्यगतगुणादिकं प्रति कारणस्थगुणानां समवायि अन्यकारणं नाम असमवायिकारणत्वं स्वीक्रियते वैशेषिकाणां समये द्रव्यसमवायिकारणविषये संयोगः द्रव्यकारणम् इति स्वीक्रियते असमवायिकारणविषये एवं स्थितेऽपि सिद्धान्ते एवं कारणगुणानां कार्यगुणानां मध्ये कार्यकारणभावः इति सामान्यतः सर्वत्र स्वीक्रियते इति सिद्धान्ते स्थितेऽपि वैरूप्यं व्यत्यासः कृतः वर्तते त्रेणुकपरिमाणद्वेणुकपरिमाणरूपकार्यद्वयविषये तत्र त्रेणुकपरिमाणं द्वेणुकेन द्वेणुकगतपरिमाणेन न जायते द्वेणुकपरिमाणं परमाणुगतपरिमाणेन न जायते एवञ्च अन्यत्र त्रेणुकचतुर्णुकादिस्थलेषु यत्परिमाणं चतुर्णुकादिषु तत्र कारणगतमहत्त्वपरिमाणं कारणं यथा स्वीक्रियते तथा त्रेणुकविषये त्रेणुकविषये परमाणुविषये तद्गतपरिमाणविषये कारणत्वं न स्वीक्रियते इति यः तन्मते व्यत्यासः कृतः वर्तते तत्र विमर्शः क्रियते महत्वात् दीर्घत्वाच्च यथा कार्यमुत्पद्यते तथा ह्रस्वत्वात् पारिमाण्डल्याच्च कार्यम् उत्पद्येत इति आचार्यैः व्याख्या आरब्धा वर्तते अभिप्रायः स्पष्टः परिमाणत्वम् उभयत्र साधारणतया वर्तते एवञ्च समवायिकारणनिष्ठपरिमाणत्वम् उभयत्र यदा तुल्यं महत्त्वे एवं जणुकगते ह्रस्वत्वे परमाणुगते पारिमाण्डल्ये तत्र एकस्य कारणत्वं स्वीक्रियते अपरस्य कारणत्वं न स्वीक्रियते इत्येवं रीत्या यः विचारः कृतः सः न युक्तः परिमाणत्वविशेषात् समवायिकारणनिष्ठपरिमाणत्वविशेषात् तयोरपि कार्यगतपरिमाणं प्रति कारणत्वं स्वीकर्तव्यं भवति इति तन्मतानुसारेण आक्षेपः तन्मतरीत्या विचारं स्वीकृत्य आक्षेपः कृतः तार्किकप्रक्रियामनुसृत्य कुतः सिद्धान्ते तु कारणगुणाः एव कार्ये भासन्ते कार्ये ज्ञायन्ते इति स्थितिः तत्र कारणगुणेन कार्यगुणं जायते इत्येवं रीत्या विचारः नास्ति अतः सदसत्कारणतावादः वर्तते सिद्धान्ते असत्कारणतावादः वर्तते इति कृत्वा अन्यदेव परिमाणं जायते इति ये वदन्ति तान् प्रति तद्रीत्या एव अत्र विचारः प्रवृत्तो वर्तते इति स्थितिः तत्र ते वृथा एवं व्यत्यासं न कृतवन्तः तैरुक्तं वैरूप्यं तत्र कारणं वैरूप्यं वर्तते महत्त्वस्य त्रेणुकगतमहत्त्वस्य तत्कार्य चतुर्णुकगतमहत्त्वस्य सारूप्यं साजात्यं वर्तते परन्तु द्वेणुकगतस्य ह्रस्वत्वस्य त्रेणुकगतस्य महत्त्वस्य च वैजात्यं वर्तते विजातीययोः परिमाणयोः कार्यकारणभावः न भवति इति कृत्वा तत्र वैरूप्यं दृष्ट्वा कार्यकारणभावः न स्वीक्रियते इति ते
वदन्ति तान् प्रति अथ उवाच विद्याधीशः स्वयं प्रभुः महत्वात् महद्दीर्घवत्वा ह्रस्वपरिमण्डलाभ्याम् ओम् इति आचार्यैः अनुव्याख्याने एवं रीत्या तन्मतं प्रतिपाद्य तत्र विमर्शः इदानीम् आरभ्यते इति स्थितिं प्रदर्शितवन्तः तत्र प्रथमतः अयं विचारः भवति महत्वात् दीर्घत्वाच्च यथा कार्यम् उत्पद्यते ह्रस्वत्वात् पारिमाण्डल्याच्च कार्यम् उत्पद्येत इति व्याख्यानं यत्कृतं तादृशव्याख्यानप्रयोजकशब्दः सूत्रे अस्ति चेत् व्याख्यानं समीचीनं व्याख्याकृता महत्वात् दीर्घत्वात् यथा कार्यम् उत्पद्यते महत्ववाचकशब्दः सूत्रे न श्रूयते महद्दीर्घवत् इति शब्दः श्रूयते एवञ्च महद्दीर्घवत् इति शब्दश्रवणे महद्दीर्घ महतः दीर्घात् यथा इति व्याख्यानं कर्तव्यं महत्वात् दीर्घत्वात् इति व्याख्यानं भवद्भिः क्रियते तत् कथं सङ्गच्छते इति सामान्यतः शङ्का भवति तत्र समाधानम् उक्तं भवप्रधानो निर्देशः इति महच्छब्दः दीर्घशब्दः ह्रस्वशब्दः परिमण्डलशब्दः सूत्रघटकाः एते शब्दाः भावप्रधाननिर्देशरूपाः भावप्रधाननिर्देशो नाम प्रकृतिजन्यस्वारसिकबोधनिरूपितमुख्यविशेष्यतानिरूपितप्रकारतापन्नविशेषताकबोधजनकशब्दः इति भावप्रधाननिर्देशशब्दार्थः एवञ्च महच्छब्देन महत्त्वप्रकारकव्यक्तिविशेष्यकबोधः स्वरसतया यः भवति प्रकृतिजन्यस्वारसिकबोधनिष्ठमुख्यविशेषतानिरूपितप्रकारतापन्नः यः महत्त्वरूपधर्मः तन्निष्ठमुख्यविशेषताकबोधजनकः अयं शब्दः इति भावप्रधाननिर्देशः एवञ्च भावप्रधाननिर्देशविधया प्रकृते सूत्रस्य योजनां स्वीकृत्य यथा महत्वात् दीर्घत्वाच्च इत्यादि भाष्यकाराणां व्याख्यानप्रवृत्तिः इति तत्र एकादशो निरूपितं वर्तते अत्र विचारः भवति भावप्रधाननिर्देशेन व्याख्यानं युक्तं वा भवितृप्रधाननिर्देशेन व्याख्यानं युक्तं वा इति विचारः भावप्रधाननिर्देशेन व्याख्यानं क्रियते ग्रन्थकारैः कदा साध्यविधा नित्या अनित्या च इत्यादि स्थले यदा भवितृप्राधान्यनिर्देशेन उपपादनं कर्तुं न शक्यते तदानीमेव भावप्राधान्यनिर्देशमाश्रित्य व्याख्या क्रियते भवितृप्राधान्यनिर्देशे निर्देशेन व्याख्यानकरणवेलायाम् अनुपपत्तिदर्शने तदानीं भावप्राधान्यनिर्देशपर्यन्त अनुधावनं क्रियते इति स्थितिः प्रकृते भवितृप्राधान्यनिर्देशानुसारेण व्याख्याकरणे का उपपत्तिः इति विचारे सत्येव भावप्रधाननिर्देशः यः कृतः तस्य सौष्ठवं ज्ञातुं शक्यते एवम् अत्र स्थितिः वर्तते इदानीं वैशेषिकमतनिरासार्थमिदं सूत्रं प्रवृत्तं वर्तते यादृशरीत्या अर्थकरणे वैशेषिकानाम् अनिष्टम् आपादनं कर्तुं शक्यते तादृशरीत्या अत्र व्याख्यानं सूत्रकाराणां विवक्षितं भवति इति तु सत्यं प्रकृते च कस्मिन् विषये भवितृप्राधान्यनिर्देशेन तन्मतनिरासस्य अत्र अवसरः भवेत् इति विचारं कुर्मः इदानीं तत्र महत् दीर्घ इति शब्दयोः यदि व्यक्तिवाचकत्वं न तु महत्त्वदीर्घत्वरूपपरिमाणवाचकत्वं तदानीम् अर्थः कथं भवति यथा महतः दीर्घात् कार्यमुत्पद्यते तथा ह्रस्वात् परिमण्डलात् कार्यमुत्पद्येत नानिष्टं स्वीक्रियते एव ह्रस्वात् तृणकात् कार्यम् उत्पद्यते एव तृणकात्मकम् एवं परिमण्डलात् जनकरूपं कार्यम् उत्पद्यते इति स्वीक्रियते एव अनिष्टं नास्त्येव यदनिष्टमापाद्यं तदनुसारेण अर्थः अत्र निरूपणीयः तस्मात् महद्दीर्घवद्वा ह्रस्वपरिमण्डलाभ्याम् इति सूत्रस्य भवितृप्राधान्यनिर्देशं पुरस्कृत्य व्याख्या यदि क्रियते तदानीं वैशेषिकसमयस्य निरासस्य अवसरः नास्ति तस्मात् भावप्राधान्यनिर्देशं स्वीकृत्य तन्मतनिरासः अत्र यथा भवति तथा व्याख्या युक्ता अथ महतः दीर्घात् यथा कार्यमुत्पद्यते तथा
तस्वात् परिमंडलात् कार्यमुत्पद्येत एवं रीत्यापादने अनिष्टापत्तिर्न भवेत् सम्पूर्णं वाक्यं एकरूपतया संयोज्य नाम महत् ह्रस्व परिमंडलाभ्यां महत् दीर्घं एतद्रूपं कार्यं यथा उत्पद्यते ह्रस्व परिमंडलाभ्यां महत् दीर्घौ यथा उत्पद्येते महद्दीर्घ महदात्मकं दीर्घात्मकं वा तत्र व्याख्याभेदः भवेत् यथा उत्पद्यते तथा अत्र स्वीक्रियते चेत् तदानीं को दोषः इति कश्चन विचारम् अत्र कर्तुं शक्नोति तत्र इदं वक्तव्यं भवति यदि महतः दीर्घात् यदि ह्रस्वात् परिमण्डलात् महत् दीर्घम् उत्पद्यते यथा इति उच्यते चेत् तदानीं सूत्रस्य दृष्टान्तमात्रप्रदर्शनपरत्वं स्यात् न तु दाष्टान्तिकपरत्वं दृष्टान्तपरत्वं दाष्टान्तिकपरत्वम् उभयं यथा लभ्यते तथा व्याख्या क्रियते चेत् तत् सुष्ठु भवति केवलं दृष्टान्तमात्रपरत्वेन सूत्रस्य उपयोगं कृत्वा तदनुसारेण यद् अनभिमतं वैशेषिकादीनां किमपि तादृशम् अर्थं संयोज्य व्याख्या क्रियते चेत् तदानीं सूत्रकाराणां न्यूनता तादृशदाष्टान्तिकस्य अनुक्तिरूपन्यूनता भवति नाम इयं न्यूनता भावप्राधान्यनिर्देशास्त्रेण पक्षेपि वर्तते एव तत्रापि अध्याहारः आवश्यक एव कुतः केवलं महत्वात् दीर्घत्वात् यथा ह्रस्वात् परिमण्डलात् ह्रस्वत्वात् पारिमाण्डल्यात् तथा इति कथनमात्रेण वाक्यसमाप्तिर्नास्ति एवञ्च अध्याहारः उभयत्र तुल्यः एवञ्च अध्याहारस्य तुल्यत्वे पवित्रप्राधान्यनिर्देशं पुरस्कृत्य अध्याहारं कुर्मः भावप्राधान्यनिर्देशं पुरस्कृत्य कुतः अध्याहारः कर्तव्यः इति अत्र पुनः विचारः कर्तुं शक्यते तत्र एवं समाधानं भवति यद्येवं रीत्या उच्यते चेत् तदानीं दृष्टान्तस्य अनभिमतस्य कस्यचन विषयस्य अध्याहारं स्वीकृत्य यद्यपि योजना कर्तुं शक्यते परन्तु यः अध्याहृतः विषयः सः सूत्रसूचितः भवति चेत् तदानीं सः स्वारसिकः प्रकृते महत्वात् दीर्घत्वात् यथा कार्यम् उत्पद्यते इति व्याख्याने तु सूत्रसूचितः विषयः अध्याह्रियते इति विशेषः कथं तत्र पञ्चमी वर्तते ह्रस्वपरिमण्डलाभ्याम् यदा पञ्चम्या कारणत्वं ज्ञायते तदानीं तु यथा नमामि इत्यादि उत्तमपुरुषप्रयोगस्थले तत्र अहमिति अर्थः लभ्यते इति स्थितिः अनुक्तावपि तथा अत्र पञ्चमीनिर्देशे सति कार्यमुत्पद्यते इति तु साक्षादेव लभ्यते एव पञ्चमीमहिम्ना अतः कार्यमुत्पद्यते इति यः अध्याहारः सः सूत्रसूचितः अध्याहारः भवति अत एव भाष्यकारैः महत्वात् दीर्घत्वात् यथा कार्यम् उत्पद्यते यद्यपि परिमाणम् उत्पद्यते इति तादृशकार्यस्य वर्णनं कर्तव्यमासीत् परन्तु तादृशरीत्या शब्दप्रयोगः कृतः कार्यम् उत्पद्यते इति अध्याहारः सः अध्याहारः सूत्रसूचितः भवति तस्मात् भावप्राधान्यनिर्देशाश्रयणे सूत्रसूचितः अध्याहारः अत्र स्वीकृतः वर्तते भवितप्राधान्यनिर्देशपुरस्सरं यदि अन्यत् किमपि अध्याह्रियते तन्मत अनभिमतः विषयः तदानीं सः सूत्रसूचितः न भवति इति एको विशेषः अन्यच्च मया समाप्यते अवश्यं तत्र एकत्र मया स्थीयते तद्विषयेपि आगमिष्यामि अनन्तरं सूत्रसूचितविषय अध्याहारः द्वैतमते वर्तते इति विशेषः अन्यच्च तत्र भावप्राधान्यनिर्देशः कुतः आश्रियते इति विचारे सूत्रकाराः यन्मतनिरासार्थं प्रवृत्ताः तन्मते यादृशनिर्देशः वर्तते तादृशनिर्देशानुसारेण सूत्रं प्रणयन्ति इति स्थितिः इति अत्र विशेषः वर्तते सूत्रकाराः वैशेषिकसमयस्य निरासार्थं प्रवृत्ताः वैशेषिकसमये तावत् या प्रक्रिया अत्र निरस्यते परिमाणकारणताविषये असमवायकारणताविषये तत्र कारणबहुत्वाच्च महत् अतो विपरीतम् अणु इति वैशेषिकसूत्रे महत् अणु इति भावप्राधान्यनिर्देशेन तत्र विचारः कृतः वर्तते
एवं च सूत्रकाराः ब्रह्मसूत्रकाराः वैशेषिकसूत्रकाराणां यः विषयः अत्र निरसनीयः इति तेषां मनसि वर्तते तादृशशब्दं पुरस्कृत्य निरासः क्रियते चेत् तत्र श्रोतारः सुष्ठु ज्ञातुं प्रभवन्ति ओ तत्र वैशेषिकसूत्रे यादृशमहच्छब्दप्रयुक्तः तादृशशब्दप्रयोगं कृत्वा एते निरासं कुर्वन्ति इति तस्यां प्रक्रियायां विषये एतैः निरासः अत्र क्रियते इदञ्च सूत्रस्य भूषणं भवति कुतः सूचनात् सूत्रमुच्यते इति अस्ति तदपि अस्ति अग्रे वर्तते अस्ति अग्रे वर्तते इदानीं महद्दीर्घवद्वा ह्रस्वपरिमण्डलाभ्याम् इति विषये भावप्राधान्यनिर्देशः कुतः कृतः इति विचारः सञ्जातः अपरोऽपि विशेषः गुर्वध्यदीपिकायां महानुभावैः प्रतिपादितः तत्र भावप्राधान्यनिर्देशः यद्यपि न आवश्यकः इति भवेत् स्वायत्ते शब्दप्रयोगे किमिति भावप्राधान्यनिर्देशं कृत्वा व्याख्यानं कुर्वन्तु शिष्याः इति कष्टं प्रति कारयन्ति व्यासमहानुभावाः इति मनसि भवेत् परन्तु तत्र व्यासदेव हृदयापि वल्लभम् इति भाष्यस्य गौरवं वर्तते तत् ते निरूपयन्ति भाष्यकाराणां तादृशव्याख्यानस्य सिद्धान्त अनुसारेण अन्योपि विषयः वैशेषिकमतस्य मतप्रक्रियायाः निरासः अत्र वर्तते एतावत्पर्यन्तं परिमाणयोः कार्यकारणभावविषये निरासः वर्तते इति स्थितिः तावन्मात्रं न गुणगुणिनोः अभेदः इत्यपि सिद्धान्तः गुणगुणिनोः भेदः इति वैशेषिकमतम् एवञ्च वैशेषिकमतस्य गुणगुणिभेदवादस्य निरासोऽपि गुणगुणिनोः एकशब्दप्रयोगं स्वीकृत्य सिद्धान्तः यः क्रियते तेन तादृशवादस्यापि निरासः अत्र सूचना निरासस्यापि आवश्यकता वर्तते इति तत्प्रक्रियानिरासोऽपि अत्र यथा भवेत् तथा अत्र भावप्राधान्यनिर्देशस्य योजना समीचीना भवति इति व्याख्यां कुर्वन्ति एतावत्पर्यन्तं भावप्राधान्यनिर्देशः कुतः सञ्जातः इति विचारः जातः इदानीं महत्त्वात् दीर्घत्वात् यथा कार्यम् उत्पद्यते तथा ह्रस्वत्वात् पारिमाण्डल्यात् कार्यम् उत्पद्येत इति व्याख्यानम् अनुसारेण सूत्रस्य केन केन शब्देन कथम् अयमर्थलाभः भवति इति विचारं कुर्मः तत्र महद्दीर्घवत् इति वृत्तिर्वर्तते तत्र महद्दीर्घवत् इत्यत्र का वृत्तिः किं केन लक्षणेन भवति इति अत्र प्रथमतः एकः विचारः महद्दीर्घवत् इति विषये भाष्यकाराणां व्याख्यानं यद्वर्तते तदनुसारेण प्रथमतः विचारः कर्तव्यः कुतः वर्णकान्तरं बहुधा वर्तते अस्मिन् विषये परन्तु भाष्यकाराणां वचनं परमसिद्धान्तः भवति अन्येपि सिद्धान्ताः एव आनुषङ्गिकतया ते सर्वे भवन्ति तत्र व्याख्यायां राघवेन्द्रतीर्थश्रीपादैः अत्यन्तं सुष्ठु एवं विचारः प्रतिपादितः वर्तते तदनुसारेण महद्दीर्घवत् इत्यत्र कथम् अत्र केन लक्षणेन वृत्तिः क्रियते इति विचारे महद्दीर्घाभ्यां तुल्यं महद्दीर्घम् एवं रीत्या अत्र तेन तुल्यं क्रिया चेद्वतिः इति तत्र वतिप्रत्ययविषये सूत्रद्वयं यद्वर्तते तत्र तस्यैव इति अनन्तरं तेन तुल्यं क्रिया चेद्वतिः इति प्रथमं सूत्रम् एवञ्च यत्र क्रियातुल्यं वर्तते तुल्यशब्दयोगेन तृतीया यस्य भवति तदनन्तरं वतिप्रत्ययः भवति प्रकृते च महद्दीर्घाभ्यां तुल्यं महद्दीर्घवत् एवञ्च महद्दीर्घाभ्यां महद्दीर्घशब्दात् अनन्तरं वतिप्रत्ययः बोधस्तु कथं भवति इति चेत् इदानीं क्रियातौल्ये इदं सूत्रं प्रवृत्तं वर्तते इति कृत्वा महद्दीर्घाभ्यां यथा कार्यम् उत्पद्यते एवञ्च उत्पत्त्योः अत्र तौल्यता तुल्यत्वम् अनन्तरं तत्र ये ये समर्पकाः भवन्ति तत्र यथासम्भवं तुल्यत्वं योजनीयम् एवं रीत्या तत्र विचारः वर्तते तत्र दृष्टान्तः दत्तः पूर्ववत्सनः इति तत्र व्याकरणशास्त्रे पूर्ववत् इत्यस्य व्याख्यानावसरे एवं रीत्या तत्र विचारः कृतः वर्तते
तेन तुल्यं नित्यनेन तेन इति तृतीया कथनमात्रेण तृतीयान्तादेव वतिः तृतीयार्थः अत्र स्वीकर्तव्यः इति न अत्र स्वीकर्तव्यं तुल्यार्थयोगे तृतीया भवति तावन्मात्रं तृतीयायाः प्रसक्तिः अर्थस्तु सप्तसु विभक्तिषु विभक्तिषु तादृश तृतीयायाः अर्थः भवति यथा देवदत्तः अधीते ब्राह्मणेन तुल्यम् अधीते वैश्यः इत्युक्ते तत्र ब्राह्मणः इव इत्येव तत्र अर्थः परन्तु ब्राह्मणेन तुल्यम् इति अध्ययनक्रियायाः तत्र तुल्यता प्रतिपाद्यते इति तत्र वैश्यः अधीते ब्राह्मणवत् ब्राह्मण इव वैश्यः अधीते ब्राह्मणेन तुल्यम् अधीते एवं सप्तसु तत्र विभक्तिषु तृतीया अर्थः तत्र योजितः भवति एवञ्च अयं तत्र व्याख्यायां प्रथमतः प्रतिपादितः एकः प्रकारः महद्दीर्घवत् इत्यत्र महद्दीर्घाभ्यां तुल्यं महद्दीर्घवत् इति अपरः प्रकारः भवति तत्र तस्यैव इति सूत्रं यद्वर्तते तस्य सूत्रस्य अत्र योजनां स्वीकृत्यापि तत्र महद्दीर्घवत् इति स्वीकर्तुं शक्यते को विशेषः यदा तेन तुल्यं क्रिया चेद्वतिः इत्यनेनैव अत्र उपपत्तिर्भवति तर्हि तद्विहाय तत्र तस्यैव इति पर्यन्त अनुधावनेन किमपि लभ्यते चेदेव तादृशविचारः कर्तव्यः तावत्पर्यन्त अनुधावने किं तत्र क्लेशः वर्तते चेदपि तावत्पर्यन्तम् अनुधावनं क्रियते तत्र कश्चन विशेषः लभ्येत क्लेशः अपि तदानीं सोढुं युक्तं भवति इदानीं तत्र कः विशेषः इति चेत् तत्र तस्यैव इत्यत्र द्रव्यगुणक्रिया तुल्यता यत्र स्वीक्रियते तदानीं तस्य सूत्रस्य सार्थक्यम् इति व्याकरणशास्त्र अनुसारेण जानन्त्येव प्रकृते क्रियातुल्यता अत्र साक्षात् लभ्यते अपेक्षितं वर्तते द्रव्यतुल्यता महद्दीर्घपरिमाणयोः तुल्यत्वं परिमाणत्वं समानं वर्तते महत्वं दीर्घत्वात् महत्वात् दीर्घत्वात् यथा कार्यम् उत्पद्यते तथा ह्रस्वत्वात् इति अस्माकं विषयः महत्वदीर्घत्वयोः ह्रस्वत्वपारिमाण्डल्ययोः तुल्यत्वं प्रतिपादनीयं केवलम् उत्पत्तिमात्रं तुल्यत्वं न तद् आनुषङ्गिकतया तावत्पर्यन्तं गम्यते इति चेत् पारम्पर्येण भवति साक्षादेव तत्र द्रव्यतुल्यत्वं गुणतुल्यत्वं येन सूत्रेण भवितुमर्हति तत्सूत्रसंयोजनया अत्र व्याख्यानं कर्तुं शक्यते वा इति विचारं पुरस्कृत्य तत्र तस्य इति सूत्रं स्वीकृत्यापि व्याख्यानं कृतं वर्तते तदानीं कश्चन क्लेशः भवति चेत् सः सह्यते इत्येवं रीत्या तत्र स्थितिः तत्रापि वैविध्यं वर्तते तत्र तस्य वा इति सूत्रयोजनां कृत्वा तत्र व्याख्यानं क्रियते चेत् तत्र वर्धमानोपाध्यायाः प्रकाशे यथा प्रतिपादनं कुर्वन्ति तदनुसारेण एका व्याख्या भवति तदनुसारेण तु एवं व्याख्यातं वर्तते तत्र तस्यैव इत्यत्र यद्यपि षष्ठ्यन्तात् वतिः प्रकृते तु महत्वात् दीर्घत्वात् यथा कार्यम् उत्पद्यते इति व्याख्यानं स्वीक्रियते तदानीं पञ्चम्यन्तात् वतिः कर्तव्या तथा अनुशासनं नास्ति कथं क्रियते इति विचारे तत्र यथा महानसवत् खटवत् इत्यादि अनुमानप्रयोगस्थलेषु तत्र प्रायिकतामाश्रित्य तत्र तस्यैव इत्यस्य प्रायिकतामाश्रित्य तल्लक्षणेन साधुत्वं स्वीक्रियते घटः इव घटवत् न तु घटस्य इव इति तत्र यथा स्वीक्रियते तथा इति अनुसरणं कृत्वा तदानीं ते तत्र तस्यैव इति सूत्रेण अत्र महद्दीर्घवत् इत्यस्यापि साधुत्वं सम्पादयितुं शक्यते प्रायिकतापक्षेण इत्येवं रीत्या व्याख्याकाराः अत्र निरूपितवन्तः सन्ति इदानीं महद्दीर्घवत् इति पर्यन्तं वृत्तिविचारपर्यन्तं विषयः सञ्जातः अत्र किमपि वक्तव्यं चेत् समासः आम् उभयरीत्या आम् महद्दीर्घवत् इति एकं पदम् एकं पदम् एवं महच्छब्दस्य महत्त्वं दीर्घशब्दस्य दीर्घत्वं तत्र द्वन्द्वः तत्र तथा न भवति द्वन्द्वः न भवति सूत्रेण यदा
वैश्याद अधीते ब्राह्मणवत् वैश्याद अधीते ब्राह्मणेन तुल्यं वैश्याद अधीते तदेव वैश्याद इति पृच्छति ब्राह्मणेन तुल्यं अधीते वैश्यात् तदानीं ब्राह्मणवत् इति उच्यते इदानीं वैश्याद इति पञ्चम्या वैश्यस्य अध्ययनं कर्तृत्वं नास्ति अध्ययनं प्रति तस्य कारणत्वं वर्तते कर्तृत्वं नास्ति एवञ्च कारणत्वेन रूपेण क्रियायोगः वर्तते वैश्यस्य कारकत्वेन तत् स्वीकृतमस्ति पूर्वोत्सनः इत्यत्र पूर्वस्मादिव पूर्ववत् पूर्वेण तुल्यं पूर्ववत् तत्र पूर्वस्मादित्येव व्याख्यानं क्रियते पूर्वोत्सनः इत्यत्र व्याकरणशास्त्रमर्यादया विचारः क्रियते चेत् तत्र यथा स्वीकृतं तत् अङ्गीकर्तव्यं भवति तथा निर्बन्धः नास्ति अत एव तुल्यार्थयोगतृतीयायाः विभक्त्यर्थे अन्यविभक्त्यर्थेषु भवति इति तत्र दृष्टान्तः प्रदर्शितः वर्तते सर्वविभक्त्यर्थः इति इदानीं महद्दीर्घवत् इति वृत्तिविचारः सञ्जातः इदानीं निरासः वैशेषिकमतः प्रक्रिया निरासः यः तस्य विषये उच्यते तत्र सिद्धान्तिनां यः अत्र विशेषतः प्रतिपादितः विषयः तस्य उपस्थानम् अत्यन्तम् आवश्यकम् इति कृत्वा साक्षात् तत्र बहु उच्यते चेत् घण्टाद्वयं तत्र जनुकपरिमाणं कार्यपरिमाणं पक्षीकृत्य एकम् अनुमानं कुर्मः त्रिणुकपरिमाणम् अथवा त्रिणुकपरिमाणम् उभयमपि तत्र स्वसमवायकारणपरिमाणजन्यं कार्यपरिमाणत्वात् महत्व त्रिणुकपरिमाणवत् एवं चतुर्णकपरिमाणवत् इति कार्यपरिमाणकपक्षः एवं रीत्या कारणपरिमाणकपक्षः प्रकारान्तरेण तत्र कर्तुं शक्यते एवं अनुमानस्य सारस्तु अयं भवति यथा परिमाणजनकत्वं गणकपरिमाणस्य वर्तते तथा गणकपरिमाणस्यापि स्वकार्यपरिमाणजनकत्वं भवेदेव इति तत्र वैरूप्यं चिन्त्यते तार्किकैः एकत्र महत्त्वं सजातीयं वर्तते गणके चतुर्णके च गणकत्रिणकयोः परमाणुगणकयोर्मध्ये परिमाणस्य साजात्यं नास्ति पारिमाण्डिल्यं ह्रस्वत्वम् इति तयोर्मध्ये वैजात्यं ह्रस्वत्वं महत्त्वम् इति गणकत्रिणकयोर्मध्येपि वैजात्यम् अतः वैजात्यं वर्तते इति कृत्वा तत्र कार्यकारणभावः न स्वीक्रियते तत्र सिद्धान्तिनाम् अनुमानसारः एवं वर्तते सदृशं कार्यं जायेत यथा इत्यस्य तावत्पर्यन्तं व्याख्यानं कृतं केवलं कार्यं जायेत इति न अस्माभिः सदृशं कार्यं जायेत इति न अस्माभिः उच्यते तत्र अनुव्याख्यानेपि सदृशं जायेत सदृशं कार्यम् इति सदृशकार्यस्यैव उत्पत्तिः स्यादित्यावर्ति क्रियते एवञ्च परमाणुतः जणुके परमाणुपरिमाणसदृशं परिमाणं जायेत द्वणुकतः त्रिणुके द्वणुकपरिमाणसदृशपरिमाणं जायेत इत्येव उच्यते अतः यत्किञ्चित् परिमाणं तत् परिमाणान्तरं जनयेदेव इत्यपि अर्थं नास्ति खलु तर्हि न जनयेत् इयम् आपत्तिः उच्यते परिमाणत्वेन रूपेण परिमाणस्य परिमाणकारणत्वम् इति न उच्यते अत एव अत्र किं स्वसमवायकारणपरिमाणत्वं न हि आकाशादिगतं परिमाणं परिमाणजनकम् अतः परिमाणत्वमात्रम् अत्र न हेतुः कृतः समवायिकारणनिष्ठपरिमाणत्वम् अत्र हेतुः कृतः एवञ्च स्वाश्रयसमवायिकारणपरिमाणत्वम् एवं रीत्या हेतुः कृतः कार्यस्य परिमाणं न जनयति विचारे गत्वा इति तैरुच्यते तद् नाङ्गीक्रियते इत्येव इदानीं विचारः परन्तु इदानीं श्रीमद्भिः आभासं किं कृतं तत् परिमाणान्तरं जनये सजातीयं परिमाणान्तरं कुतो न जनये इति आपत्तिः तत्र उक्तं गगनपरिमाणं न स्वाश्रयसमवायकारणपरिमाणं
इदं तु स्वाश्रय समवाय कारण परिमाणं यत् एवं च यथा चतुर्णकस्य स्वाश्रय चतुर्णक परिमाणस्य स्वाश्रय समवाय कारण परिमाण चिन्हत्वं वर्तते तथैव अत्रापि स्वाश्रय समवाय कारण परिमाण चिन्हत्वं परिमाणं परिमाण सामान्यम् इति न अत्र विचारः वर्तते कारण परिमाणं सजातीयं चेत् कार्य परिमाणं जनयेत् कार्यपरिमाणं कारणपरिमाणेन जायते इति तु स्वीक्रियते तत्र सजात्यं केवलम् अपेक्षितं तदपि भवतु इत्येव उच्यते तन्नास्ति वा अस्ति वा इत्येव इदानीं विचारः कर्तव्यः एवं च सजातीयपरिमाणारम्भकत्वं यथा महत्त्वस्य तथा अणुत्वस्य रस्वत्वस्यापि परपरिमाणस्य सजातीयपरिमाणारम्भकत्वं भवेत् तत्र प्रतिकूलतर्कः तत्र एवं भवति यदि परमाणुपरिमाणं स्वसदृशपरिमाणजनकं स्यात् त्रिणुके अथवा त्रिणुकपरिमाणं त्रिणुके स्वसदृशपरिमाणजनकं स्यात् तर्हि महत्त्वं अणुत्वं ह्रस्वत्वं दीर्घत्वम् इति परिमाणचतुष्टयं यत् स्वीकृतं वर्तते तत्र किं स्वीक्रियते ससदृशम् इत्यनेन यदि महत्त्वं स्वीक्रियते तर्हि कारणपरिमाणस्य महत्त्वम् आवश्यकं साजात्यार्थं यदि अणुत्वं स्वीक्रियते तर्हि कार्ये अणुत्वम् आवश्यकं महत्त्वं त्याज्यं भवति तत्र समाधानमुक्तं अणुत्वञ्च महत्त्वञ्च यतो वस्तुव्यपेक्षया
अनुत्वं महत्वं इति पृथक् नास्त्येव एकमेव परिमाणं तदेव परिमाणं वस्तुव्यपेक्षया अणुत्वेन महत्त्वेन उच्यते यथा एक एव पुरुषः सन्निकृष्टत्वेन विप्रकृष्टत्वेन पृथक् पृथक् वस्तुव्यपेक्षया उच्यते तथा प्रकृतेऽपि अणुत्वं महत्त्वञ्च एकमेव परिमाणं तथा उच्यते वस्तुव्यपेक्षया एतस्मात् अणु एतस्मात् महत् तस्मात् अणुत्वमहत्त्वयोः समावेशे बाधकं नास्त्येव कुतः तद् एकमेव परिमाणं तथा अस्माभिः निर्दिश्यते एवञ्च सारः इदं भवति परिमाणम् एकजातीयमेव परिमाणे अवान्तरभेदः नास्त्येव परिमाणे अवान्तरभेदं पुरस्कृत्य व्यवहारादिकं वस्तुव्यपेक्षया एव वर्तते तस्मात् यथा महत्त्वात् दीर्घत्वात् परिमाणं कार्यम् उत्पद्यते तत्कार्ये तथा ह्रस्वत्वात् पारिमण्डल्याच्च कार्यम् उत्पद्यते परिमाणं तु व्याप्यजातं नास्त्येव तत्र प्रमाणं नास्ति इदानीं तदुपरि विचारः भवति यदि एकत्रैव महत्त्वम् अणुत्वं मध्यवर्तिपदार्थस्य एतस्मात् अणुत्वं तस्मात् महत्त्वम् इति एवं रीत्या सर्वत्र समावेशः क्रियते इति उच्यते तर्हि परमाणु का स्थितिः सः अन्तिमः पदार्थः कुतः तस्मादपेक्षया अपकृष्टः नास्त्येव एवञ्च एतस्मादपेक्षया अस्य महत्त्वम् एतदपेक्षया अस्य अणुत्वम् इति उभयोः समावेशः परमाणौ कर्तुं न शक्यते इति विचारे प्राप्ते तदानीम् उक्तं परमाणोः अपि सभागत्वमेव परमाणोः अन्तिमत्वम् इति स्थितिर्नास्ति परमाणौ अपि भागाः सन्ति एव तार्किकैः परमाणुः इति यत् निर्दिश्यते तत्र भागः अस्ति एव अतः तद्भागापेक्षया तस्य महत्त्वं वर्तते एतद्भागात् जणुकापेक्षया तस्य अणुत्वं वर्तते अणुत्वमहत्त्वसमावेशः सर्वत्र वर्तते एव अतः अस्य नियमस्य दोषो नास्ति तर्हि तद्भागे एव विचारः भवति इति अग्रे गतं परमाणुभागे एव अणुत्वविश्रामः भवति किल इति विचारे तत्रापि नास्ति एव एवं रीत्या अनन्तभागाः स्वीक्रियन्ते एव इति सिद्धान्तस्य किम् आपादस्य इदानीं तत्र यद्यपि अनन्तांश अनन्तावयवत्वं मेरौ सर्षपे च वर्तते इति तुल्यं तथापि मेरुसर्षपयोः तुल्यता कुतो नास्ति इति चेत् आनन्त्येपि तारतम्यमस्ति इति सिद्धान्तः मेरुगत अवयवानन्त्यं सर्षपगत अवयवानन्त्यं न एकम् तयोर्मध्ये तारतम्यं वर्तते इदं कथम् इदं निरूपितुं शक्यते सर्वे जानन्ति एवं मम बुद्धिः यत् वर्तते तदा इदानीं निरूपयामि इदानीं तत्र काले दिनानन्त्यं क्षणानन्त्यं वर्तते अनन्तदिनानामपि आनन्त्यं वर्तते दिनघटकक्षणानामपि आनन्त्यं वर्तते इदानीं तयोः तुल्यत्वं भवति वा इति विचारे तुल्यता नास्ति यद्यपि दिनानाम् अग्रे आगमिष्यमाणानां पूर्वतनं पूर्वं गतानाम् आनन्त्यं वर्तते क्षणानामपि आनन्त्यं वर्तते परन्तु तयोः एकसङ्ख्या नास्ति अनन्तत्वं यद्यपि उभयत्र तुल्यं परन्तु तयोः यथा अस्माभिः तारतम्यम् अनुभूयते तथैव मेरौ सर्षपे च आनन्त्यं यद्यपि वर्तते अवयवानन्त्यं परन्तु तादृश अवयवानन्त्यं विजातीयं नाम विलक्षणं वर्तते तारतम्योपेतं वर्तते सिद्धान्ते तथा सिद्धान्ते तु द्वैतसिद्धान्ते कालस्य स्वाभाविकभेदः स्वीक्रियते औपाधिकभेदः नैव भवितुमर्हति इति विचारः वर्तते तन्निरूपणं क्रियते सिद्धान्ते काले स्वभावतः एव प्रभेदः तान् प्रति साधयित्वा एव तद् वक्तव्यं भवति तदानीं कालस्य साक्षिमात्रवेद्यत्वम् इति तत्र पार्थिवपरमाणवः अनन्ताः विशेषाः अनन्ताः परन्तु विशेषाः पार्थिवपरमाणुष्वपि इत्यर्थे जलपरमाणुष्वपि इत्यर्थे एवञ्च विशेषाः अनन्ताः पार्थिवपरमाणवः अनन्ताः अनन्त्य तारतम्यम् अवश्यम् अङ्गीकर्तव्यम् इति कश्चन दृष्टान्तः न्यायमपि अङ्गीकरणं
ప్రతి పరమాణు విశేష అనంత సృష్టి ప్రక్రియ ప్రతిపాద్యతే
सिद्धान्ते तु चतुर्विंशति तत्त्वानि स्वीक्रियन्ते प्रकृति महदहङ्कारादिरूपेण एवञ्च सर्वेषामपि भूतसूक्ष्माणां परमाणुत्वेन स्वीकारात् तदंशे अस्माकं तेषां साकं विवादः वर्तते चतुर्थे केवलम् अणुचतुष्टयं स्वीकुर्वन्ति सिद्धान्ते तु तत्र प्रकृतिमहदादि सर्वेषां पदार्थानां सूक्ष्माणां स्वीकारः वर्तते इति स्थितिः एवञ्च इदानीं द्वैतवादे मध्यमरीत्या आरम्भवादो वा परिणामवादो वा इदानीं तत्र मतस्यापि स्वीकारः कृतः एवं तत्र निमित्तकारणत्वम् ईश्वरस्य उपादानकारणत्वं प्रकृतेः एवं रीत्या तत्र भेदः वर्तते निमित्तकारणत्वेपि स्वातन्त्र्यम् अस्माकम् अधिकं वर्तते अस्वातन्त्र्यम् ईश्वरस्य नास्ति एवञ्च स्वतन्त्रनिमित्तकारणत्वम् अस्वतन्त्रपरिणामकारणत्वं तेषां प्रकृति अंशानां चतुर्विंशत्यंशानाम् इति विवेकः परिणामवादे परमाणूनां प्रवेशः किमर्थम् अपेक्षते परमाणुश्च अभिवगम्य परिणामवादः इत्युक्ते कीदृशं तत्स्वरूपं स्यात् साङ्ख्योक्तरीत्या न स्यात् परमाणूनां तत्र का अपेक्षा परिणामवादे सूक्ष्मैः कार्यद्रव्यं जायते आरम्भवादस्य प्रक्रिया इदानीं परिणामवादप्रक्रिया एतावानेव विशेषः इदानीं तत्र त्रणुकैः त्रणुकेन त्रणुकं जायते इत्यत्र अत्यन्त असदेव जायते इत्येवं रीत्या तार्किकाः स्वीकुर्वन्ति परन्तु सिद्धान्ते तदेव तदात्मना परिणमते इति स्वीकारः न तु तदतिरिक्तम् अत्यन्तासत् जायते इति सदसत्कार्यवाद असत्कार्यवादः भवति एवं सत्यम् अत एव अग्रे पूर्वमेव मया उक्तं किमिति यथा महत्वात् कार्यमुत्पद्यते तथा ह्रस्वत्वात् दीर्घत्वात् कार्यमुत्पद्येत इति इयमापत्तिः तन्मतप्रक्रियानुसारेण आरब्धा कुतः अस्मत्सिद्धान्ते कारणगुणाः एव कार्ये वर्तन्ते न तु तदपेक्षया भिन्नगुणस्य उत्पत्तिः इति सिद्धान्ते एवं स्वीकृतं वर्तते तत्र एवं वर्तते यावद्द्रव्यभाविगुणाः अयावद्द्रव्यभाविगुणाः एवं रीत्या तत्र विवेकः कृतः वर्तते इदानीं परिमाणविषयेपि अन्यगुणेषु गुणविषये इदानीं रूपादिविषयेपि कदा कदाचित् घटः श्यामः आसीत् अनन्तरं रक्तः जातः एवं रीत्या गुणविषये बहुषु स्थलेषु उत्पत्तिविनाशादिकं वर्तते एवञ्च परिमाणविषयेपि तथा भवितुमर्हति एवं तथा भवितुमर्हति तदेव मया इदानीं वक्तुम् आरब्धम् तदेव इदानीं वक्तुम् आरब्धम् इदानीं अवयव शिथिलावयवसंयोग एवं निबिडावल अवयवसंयोगादि तत्र विशेषेण तदेव परिमाणं किं किं भवति तत्र रूपान्तरम् आपन्नम् यथा द्रव्यं रूपान्तरम् आपन्नं भवति तथा परिमाणमपि रूपान्तरम् आपन्नं भवति यावत् द्रव्यभावि चेत् तदानीं न रूपान्तरम् आपन्नं तन्नित्यम् इति स्वीक्रियते यावद्द्रव्यभावि न चेत् तदानीं तद् रूपान्तरम् आपन्नम् इति स्वीक्रियते एवञ्च अन्ततो गत्वा
ಭೂತಸೂಕ್ಷ್ಮ ಪರಿಮಾಣ ಪರಮಾಣು ಚತುರ್ವಿಂಶತಿ ಪರಮಾಣ ಸ್ವೀಕೃತ ತತ್ರ ಯಾ ಸ್ಥಿತಿ ವರ್ತದೆ ತದಾರಭ್ಯ ಸರ್ವೇಷಾಂ ಪರಿಮಾಣ ಪರಿಣಾಮ ಜಾತಃ ತತ್ರ ದ್ರವ್ಯೇಪಿ ಭವತಿ ಗುಣೇಪಿ ಭವತಿ ಕ್ರಿಯಾಯಾಮಪಿ ಭವತಿ ಇದು ಸರ್ವತ್ರ ಅಪಿ ಭವತಿ ಯಥಾ ದ್ರವ್ಯಂ ಯಥಾ ತಥಾ ದ್ರವ್ಯೇ ಯಾ ಸ್ಥಿತಿ ಸೈವ ಸ್ಥಿತಿ ತದ್ಗತ ಗುಣಾನಾಂ ಅತೇವ ಅತೇವ ದ್ರವ್ಯಗುಣಯೋಃ ಅಭೇದಃ ಸ್ವೀಕೃತಃ ದ್ರವ್ಯಗುಣಯೋಃ ಅಭೇದಃ ವರ್ತದೆ ಭಾಸತೆ ನ ವರ್ತತೆ ಭವತ್ಯೇವ ಅತೇವ ಪರಿಮಾಣಂ ಭವತಿ ಭಾಸತೆ ನ ಪಟೇ ಪರಿಮಾಣ ನಾಸ್ತಿ ಭ್ರಾಂತಿ ಯಥಾ ಮೃತ್ ಮೃತ್ ಘಟಾತ್ಮನ ಭವತಿ ಸಂಖ್ಯೆ ತದೇವ ಪರಿಮಾಣ ತದೇವ ಅತೇವ ಸತ್ಯವಾನ ಇತಿ ವಿಚಾರೆ ತೇನ ರೂಪೇಣ ಅಸ್ತಿ ವಾ ಪ್ರಕಾ ರೂಪಾಂತರೇಣ ಅಸ್ತಿ ವಾ ಇತಿ ವಿಚಾರೆ ಯಥಾ ಮೃದ್ ಅಸ್ತಿ ವಾ ನಮ ಘಟ ಸಪ್ತಾದಶಾಯಾಂ ಇತಿ ಪ್ರಶ್ನೆ ಮೃದೇವ ಘಟಾತ್ಮನ ಪರಿಣತಂ ವರ್ತತೆ ಇತಿ ಭೇದಾಭೇದೇನ ಯಥಾ ಉಚ್ಯತೆ ತದ್ ಮೃತ್ ಪರಿಮಾಣಮೇವ ಇದಾನಿಂ ಘಟ ಪರಿಮಾಣಾತ್ಮನ ವರ್ತತೆ ತಥೈವ ತತ್ರ ವಿಚಾರ ಸತ್ಯಂ ತತ್ರ ಪರಿಮಾಣ
ಸಮುದಾಯಃ ಇತಿ ಯದ ದ್ವಯಂ ಯದಸ್ತಿ ತತ್ರ ಕಾರ್ಯಕಾರಣ ಭಾವ ವರ್ತತೆ ಇತ್ಯೇವ ತಾರ್ಕಿಕಾಣಾಂ ಉಪನಿಬದ್ಧ ಕಾರ್ಯಕಾರಣ ಭಾವ ಆಸ್ತೇ ತದೇ ಮಯಾ ಉಕ್ತಂ ತದೇವ ತತ್ರ ಪರಿಣಾಮೋ ನಾಸ್ತಿ ಅಸ್ಮರ್ಮತೆ ತೇಷಾಂ ಮಧ್ಯೆ ಕಾರ್ಯಕಾರಣ ಭಾವ ಪರಿಣಾಮೋ ನಾಸ್ತಿ ತಸ್ಮಾತ್ ದ್ವಯಂ ದೃಶ್ಯ ಆದೇ ತದೇ ತತ್ರ ಪರಿಣಾಮೋ ನಾಸ್ತಿ ಅತ್ರ ಪರಿಣಾಮ ಪರಿಣಾಮೇ ಜಾತೇ ವಿಷಯವ ಇತ್ಯೇವ ಪ್ರಶ್ನ ಪರಿಣಾಮೇ ಜಾತೇ ಸಂಯೋಗೇನ ಸಾಂಶತ್ವ ಸಾಧ್ಯತೆ ಇದಾನಿ
तत्र सर्वदिक्षु सम्बन्धात् इति अत्र हेतुः प्रदत्तः वर्तते. इदानीं सर्वदिक्सम्बन्धः यः परमाणुः इति तार्किकैः स्वीकृतः तस्यापि दशदिक्सम्बन्धः वर्तते इति अतः तस्य सांशत्वम् इति आगतम् इति कृतं. तत् दशदिक्सम्बन्धः इति सिद्धान्ते वर्तते. एवं स्थितिः. एवं तत्र पाषाणमध्यवर्तिपरमाणोः तत्र स्फलितः स्फलितसंयोगसत्त्वात् तत्रापि तद्दृष्टान्तेनापि सांशत्वं स्वीकर्तव्यमेव. इदानीम् अत्र एकः अन्यः सिद्धान्ते विचारणीयः प्रतिपादितः अंशः संयोगः कुत्र भवति इति विचारः. इदानीं तार्किकानां मते संयोगः अव्याप्यवृत्तिः. अव्याप्यवृत्तिः इत्यस्य तार्किकरीत्या अर्थः कः? संयोगोऽपि वर्तते अभावोऽपि वर्तते. सात्यन्ताभावसामानाधिकरणीयं. कुतः? तत्र अवयवी अवयवात् भिन्नः तन्मते. अतः अवयवीति यः स्वीकृतः संयोगाधिकरणम् अभावाधिकरणम् एकमेव. परन्तु सिद्धान्ते तावत् संयोगः प्रदेशवृत्तिः. नाम अवयविनि अवयवे वर्तते. इदानीं घटे संयोगः वर्तते चेत् घटे संयोगः घटस्य अवयवे वर्तते इति स्थितिः. एवम् अवयवे संयोगः वर्तते चेत् अवयवसंयोगः अपि तदवयवे वर्तते. एवं रीत्या अनन्त अवयवाः सञ्जाताः. अतः अनन्तेषु अवयवेषु संयोगः इति चेत् अनवस्था जाता किल इति शङ्कां स्वीकृत्य तत्र ग्रन्थकाराः वर्णितवन्तः. तत्र अनवस्था जन्यजनकभावः यदि स्वीकृतः यथा कारणसंयोगात् का हस्तपुस्तकसंयोगात् कायपुस्तकसंयोग इत्यादि रीत्या तथा अवयवसंयोगात् अवयविनि संयोगः इत्येवं रीत्या यदि सिद्धान्तः स्यात् तदानीं सा अनवस्था दोषावः. परन्तु सिद्धान्ते तथा स्थितिर्नास्ति. एक एव संयोगः अवयविनि या यः संयोगः अवयवे उच्यते अवयविनि यः संयोगः अवयवे उच्यते स एव संयोगः सर्वेषु अवयवावयवेषु तदवयवेषु एवं रीत्या स्वीकृतः वर्तते. एवञ्च अवयविनि पृथक् संयोगः अवयवसंयोगात् जातः इति स्थितिर्नास्ति. तथा स्थितिः यदि स्यात् तदानीं तत्र कारणपरम्परया अवस्था स्यात्. इदानीं तत्र अनवस्था दोषावः न भवति इति संयोगविषये सर्वदिक्ष्वपि सम्बन्धात् परमाणोपि सांशता स्वीकर्तव्या. कुतः? परमाणोपि संयोगसत्त्वे अवयवे एव तत्संयोगः इति स्थितौ एव तद्भवति. अन्यथा तु संयोगः संयोगाभावः एकस्मिन् अवयवे भवति इति अव्याप्यवृत्तित्वं तार्किकाङ्गीकृतं स्वीक्रियते चेत् तेन सांशत्वं साधयितुं न शक्यते. एवं रीत्या तत्र अवयवस्यापि परमाणोरपि सांशत्वसमर्थनार्थं संयोगस्यापि अवयवनिष्ठत्वम् अवयवेपि अवयवनिष्ठत्वम् एवं रीत्या स्वीकृत्य कार्यकारणभावः नास्ति इति कृत्वा अनवस्थायाः तत्र दोषत्वं नास्ति इति निरूपणं कृतम्. अवयविनि भावमानः यः संयोगः सः अवयविनि नास्ति एव किन्तु अवयवे एव वर्तते तथा नास्ति. इदानीं तत्र संयोगः घटे वर्तते चेत् घटे अवयवे वर्तते इति स्थितिः. एवं घटे अवयवस्य अवयविनः भेदः इति स्यात् तदानीम् अवयवे वर्तते चेत् अवयविनि नास्ति इति वक्तुं शक्यते. परन्तु अवयवस्य अवयविनः अभेदः वर्तते इति कृत्वा अवयविनि अस्ति चेत् अवयवे अस्ति इति यदुक्तं तत् अवयविनि नास्ति इति शङ्कायाः कारणं न भवति. भेदाभेदेव अवयवस्य अवयविनः इति तत्र कार्यानुसारेण भेदकार्यं किम् अभेदकार्यं किम् इति स्वीकर्तव्यं भवति. बहवः अवयवाः साक्षात् घटः परमाणुः कदापि न आगच्छति.
भिन्नाः इत्येव खलु वाच्यं तर्हि अनया परम्परया समारूपे संयोगः अपि परमाणु द्वयसंयोगापेक्षया भिन्न एव संयोगः स्यात् कपालद्वयसंयोगस्तु अस्माभिः दृश्यते कपालस्य अवयवभूतः यः अंशः अपि सोपि द्रष्टुं शक्यते तत्रापि संयोगः अस्माभिः द्रष्टुं शक्यते तर्हि इदानीम् अयं संयोगः नाम कपालद्वयसंयोगः कपाल अवयवानां यः ये संयोगाः सन्ति एते सर्वे तु दक्षिणयोग्याः संयोगाः भवन्ति तां रेणुकात् अधस्तात् नैव द्रष्टुं शक्यन्ते रेणुपर्यन्तमपि न दृश्यते एव स्थूलरूपेण तु दृश्यन्ते एते संयोगाः अत्र अवयवसंयोगः एव अवयविनि भाति अतिरिक्तः संयोगः नास्ति अवयवावयोः भेदाभेद अङ्गीकार तदपेक्षया अधिकः संयोगः नास्ति इति स्वीक्रियमाणे परमाणुद्वयसंयोगः एव तावत्पर्यन्तं भाति इति वक्तव्यं स्थापये परन्तु इदं चिन्तनीयं तत्र अवयविनि यः संयोगः सः अवयवसंयोगः इति उक्तम् अवयवे यः संयोगः सः अवयविनि संयोगः इति न उक्तम् एवञ्च प्रथमतः इदानीं घटः इति अवयवी वर्तते तस्य हस्तेन संयोगः जातः अवयविनि यः संयोगः घटे वर्तते सः संयोगः अवयवे घटावयवे इति उक्तम् अवयवे यः संयोगः वर्तते स एव घटपर्यन्तं संयोगः इति भासते इति न इति स्थितिः मया इदं वैशेषिकप्रक्रियायां तत्रापि सांशत्वम् इति स्वीक्रियते इति कृत्वा
एवञ्च तत्र संयोगः अस्ति सांशत्वं वर्तते एवं रीत्या अनन्तांशयुक्तत्वम् आनन्त्येऽपि तारतम्यम् एतत् सर्वम् अनुभवानुसारेणैव तत्र स्वीकृतं वर्तते कल्पना इति केवलं स्वीक्रियते चेत् तर्हि व्यवस्था एव विचार एव कर्तुं न शक्यते मया एवं कल्प्यते एवं कल्प्यताम् एवमेव अनुवर्तताम् इति विचारः भवति तथा कैरपि वक्तुं न शक्यते सर्वे दार्शनिकाः स्वैः यदुच्यते तत् प्रामाणिकम् इत्येव प्रतिपादनं कृत्वा एव निरूपणं कुर्वन्ति इति स्वीकर्तव्यं भवति तत्र अवयवावयवी इत्यत्र संयोगः कुत्र स्वीक्रियते यत्र विभागः भवति तत्र स्वीक्रियते अवयवीन अवयवी अवयव अवयवी अवयवयोर्मध्ये विभागः न भवति अवयवयोर्विभागः भवति तत्र संयोगः भवति न तथा न अतः तत्र इयं स्थितिः यत्र पार्थक्येन स्थितिः भवितुमर्हति विभागः भवति तत्र संयोगः इदानीं पश्यन्तु आकाशे पश्यन्तु इदानीम् आकाशस्यापि अनन्तांशत्वं स्वीक्रियते अंशस्य अंशस्य च मध्ये का स्थितिः एकांशस्य अपरांशस्य इति विचारं कुर्मश्चेत् सर्वेषाम् अंशानां तत्र अजसंयोगे अजैव संयोगः तत्र विभागः नास्ति चेदपि संयोगः स्वीकृतः तत्र अंश अंशानां मध्ये वैशिष्ट्यं न स्वीकृतः सत्यं न स्वीकृतः परन्तु तत्र अवयविनः अपि पार्थक्येन स्थितिः वर्तते अवयवस्यापि पार्थक्येन स्थितिर्वर्तते यदा ययोस्संयोगः स्वीक्रियते तयोः विभागावस्थायां पार्थक्येन स्थितिः अस्ति चेत् तत्र पार्थक्येन स्थितयोः मध्ये यदि संयोगः स्वीकर्तव्यः तर्हि विभागः पार्थक्येन स्थितिं स्वीकृत्य स्वीक्रियते पृथक् स्थितिः कदापि न भवति चेत् ययोः तत्र मध्ये संयोगः स्वीक्रियते चेत् तत्र विभागः नावश्यकः अत एव परमाणुलक्षणे इदमुक्तं सत्सु अनेकेषु अवयवेषु ययोर्मध्ये विभागः कदापि न भवितुमर्हति स परमाणुः इति परमाणुलक्षणम् युतसिद्धयोरेव संयोगः युतसिद्धिर्नाम पार्थक्येन स्थितयोर्वा तथा तदेव मया उक्तं तथा न उक्तम् अत एव मया उक्तं पार्थक्येन स्थितिर्नास्ति चेदपि संयोगः स्वीकृतः इदानीं परमाणोः अवयवाः सन्ति अंशाः सन्ति संयुक्ताः सन्ति तादृशसंयोगः संयोगः कुतः स्वीक्रियते अन्येन साकं संयोगः यदा तस्य भवति परमाणोः तादृशसंयोगः दशदिगवच्छ परमाणुः दशदिग्भागावच्छिन्नः इति कृत्वा तत्र अंशाः यदा स्वीकृताः ते अंशाः संयोगवन्तः न भवन्ति चेत् तर्हि कथं तत्र स्थिताः भवेयुः तत्र आरम्भकसंयोगः न स्वीक्रियते आरम्भकसंयोगः न स्वीक्रियते अत एव मया उक्तम् अयं प्रश्नः अस्माभिः गगनं नित्यम् अङ्गीकृतम्
भूताकाशानि व्याप्तानि तस्यापि अंशाः सन्ति परन्तु घटेपि अंशाः सन्ति घटांश अंशिनोः भेदाभेदः घटितत्वात् आकाशांशांशिनोः अभेदः सविशेषः तद्वत् परमाणो तद्भागानाञ्च सविशेषाभेदः यतः सविशेषाभेदः तत्र यादृशसंयोगः अवयवयोः भवति तादृशः सम्भावयितुं न शक्यते परन्तु संयोगः अभेदे अभेदे सति न न संयोगः स्वीक्रियते साक्षात् उक्तं क्रियाजन्यः इति नास्ति नियमः संयोगस्य क्रियाजन्यः अत एव आशसंयोगः इति मया उक्तम् इदानीं यथा देशकालयोस्संयोगः ईश्वराकाशसंयोगः तृतीयर्थः क्रियाजन्योगः यदा परमाणुवंशानाम् अजसंयोगः अस्ति तदा परमाणुः तादृश अजसंयोगजन्यत्वं नास्ति नास्ति एव एवञ्च परमाणूनाम् अपि अजत्वमेव नाम तादृशसंयोगजन्यत्वं नास्ति एव परं जडुकादीनां सत्यं सत्यम् एवञ्च विभुत्वसंयोगोऽप्यस्ति अत एव मया किमुक्तं तार्किकमतस्य द्वैतसिद्धान्तस्य च एतावानेव भेदः एवम् एतावानेव भेदः यत्र तार्किकाः परमाणुः इति स्थिताः तत्रैव कस्मिंश्चित् पदार्थे तत्र जालसूर्यपर्यचिस्थणुकापेक्षया षष्ठभागपर्यन्तं ते युक्तं ततोपि अन्यत्र गम्यते तत्र प्रमाणानुसारेण इति सा स्थितिः कुत्रचित् स्थाप्यते अन्तिमतया अयं परमाणुः इति विभागो कदापि भवितुमर्हति तदंशानां संयोगेन जन्यत्वमपि तस्य नास्ति इति स्थितिः कुत्रचित् स्वीक्रियते तार्किकमते निरंशत्वं स्वीक्रियते अस्मन्मते तु अनन्तांशत्वं स्वीक्रियते एतावान् भेदः एवञ्च परमाणुः जन्यत्वं नास्ति इति अयमंशः वैशेषिकसिद्धान्ते भौतान्तसिद्धान्ते च समासीत् एवं परमाणूनां यत् परिमाणं वर्तते तत् परिमाणमपि अजन्यं स्वामी जन्यम् इति तु नास्ति सत्यमेव नित्यमेव यथा आकाशपरिमाणं वर्तते तथैव यथा आकाशपरिमाणं तदंशेति साम्यम् इतः परं जन्य जणुकादिकार्यवृत्तिपरिमाणं तत् परमाणुपरिमाणजन्यं नेति ते वदन्ति तेषां प्रति आपादनं कुर्मः न तु न स्वीक्रियते परिणमते इति वादः किल तेषां मते तु अन्यत् जन्यते परमाणुपरिमाणादन्यत् जडकपरिमाणम् इति तयोर्मध्ये व्यत्यासः वर्तते न तथा अस्माकं सिद्धान्ते अपि अग्रे प्रथमतः एव इदं मया स्पष्टीकृतम् आपादनतया इदं क्रियमाणं वर्तते न स्वसिद्धान्तानुसारेण एवं स्थितिः इति ह्रस्वपरिमण्डलाभ्याम् इत्ययमंशः आपाद्यः एव परन्तु महद्येर्भवत् इति तु तदीयसिद्धान्तः एव दृष्टान्ततया दत्तः तदीयसिद्धान्ततया प्रदत्तं दृष्टान्तं स्वीकृत्य तदीयसिद्धान्तानुगुण्येन यथा आपादनं कर्तुं शक्यते तथा उच्यते वैरूप्यं कारणम् इति तैः तत्र मध्ये विचारः आगतः वैरूप्यं नास्ति इति तु अस्माकं सिद्धान्तः प्रतिपादितः अनुतरत्वापत्तिः कर्तुं न शक्यते तदुपेक्षया वर्तमानत्वं भवति एव
अपेक्षया अस्माकं घटः अणुः इति तदेव आनंदोभ्यासा एवं बहूनि चित्रणानि भगवती
विशेष गुणविशेषान् प्रतिपादयन्ति सर्वेषां विरोधः भवति केवलम् अष्टगुणतत्त्वम् इति स्वीकारे सत्यति इति असन्ति इति परमाणु जगत्कारणत्वे विरोधः न अत्र उक्तः वर्तते सत्यं तदेव एवम् इदानीं समवायां पूर्वमाञ्च साम्यादनवस्थितेः एवं नित्यमेव च भावात् उभयथापिनकर्मातस्तद्भावः बहुषु सूत्रेषु तत्र समयनिरासः इदानीं क्रियमाणः वर्तते समयनिरासस्य प्रयोजनं किम् इति अनुपपन्नभाषिणः अतः तन्मते अन्यत्र विरुद्धतया यदुक्तं तत् सर्वथा अग्रह्य एवञ्च अष्टगुणकत्वमात्रम् इति यदुक्तं तत् साक्षात् निरसनीयम् इति कृत्वा अत्र प्रयत्नः न क्रियते अष्टगुणकत्ववादिनः अनुपपन्नभाषिणः सन्ति बहुषु स्थलेषु इति एवमेव बहूनि अधिकरणानि निरासपराणि असमवायकारणविषये एवं प्रलयविषये एवं बहुषु तेषां प्रक्रियाविषये जगत्कारणत्वादि अनुपपन्नं ये भाषन्ते तेषां तु अष्टगुणकत्वभाषणमपि अनुपपन्नमेव इति केवलं परिमाणविषये परिमाणविषये यत् तेषां प्रक्रिया सा अनुपपन्नता तेन अनुपपन्नभाषया निराकृता अनुपपन्नभाषित्वसमर्थनार्थं तत्र परमाणुपरिमाणविषये विचारः एकः एवं परमाणोः निरंशत्वविचारः अपरः एवं गुणगुणिनोः भेदः अत्यन्तभेदः इति विषयः एवम् अनेकविषयान् स्वीकृत्य तन्मतविमर्शः स्वसिद्धान्तस्य अत्र भेदः यः भवति तः सः अत्र कृतः अतएव वा शब्दार्थः अत्र अवलोकनीयः महद्दीर्घवद्वा एकम् अवशिष्टम् आसीत् इदानीं तद् उच्यते चेत् पूर्णं भवति इति कुतः न चेत् तयोरपि कारणत्वं न स्यात् इति भाष्ये वा इत्यस्य अर्थः महद्दीर्घवद्वा ह्रस्वपरिमण्डलाभ्याम् इत्यत्र वा इति एवं यदि न चेत् एवम् इत्या भवन्तः इति न स्वीकुर्वन्ति तर्हि महद्दीर्घयोरपि महत्त्वदीर्घत्वयोरपि स्वकार्यपरिमाणारम्भकत्वं न स्यात् विशेषाभावात् एवं रीत्या आपादनम् अत्र कृतं वर्तते तथा च निवनं करोमि वन्दे मन्तपाशदरं दिव्यार्भकाकृतिं शिखाबन्धत्रयोपेतं वैष्णीमध्वकराञ्चितं श्रीगुरुभ्यो नमः संस्कृतमहापाठशालायां प्रतिस्थातिनक्षत्रं सभा संयोज्यते इति महत्प्रमोदस्थानं शास्त्रगोष्ठ्याः संस्कृतभाषायाश्च प्रोत्साहः भवति संस्कृतभाषा डेड् लाङ्ग्वेज् विनष्टा इति या प्रथा सा प्रथा समीचीना न भवति परन्तु संस्कृतभाषा जीवति इति अत्र वयं पश्यामः अतः महान् सन्तोषः एषः विषयः
शास्त्र गोष्ठी अत्र प्रवर्तते या विद्या अध्ययन क्रियते विद्यायाः प्रदर्शनम् अपि अत्यावश्यकम् यदि विद्या अधीता भवति परन्तु तस्याः प्रदर्शनं नास्ति चेत् पुरस्कारः नास्ति चेत् को वा अधीयता अतः अध्ययनस्य फलम् एतादृशी गोष्ठी अतः प्रतिस्वातीनक्षत्रम् यदि एतादृशी गोष्ठी प्रवर्तते विदुषां विहारः भवति विद्यार्थिनां च अवकाशः लभ्यते अतः निरन्तरं प्रवृत्ति भवेत् अद्य च विदुषां विचिराचार्याणां महद्दीर्घवद्वा स्वपरिमण्डलाभ्याम् इति अधिकमधिकृत्य चिन्तनं जातम् तत्र तार्किकमतनिराकरणम् अत्र कृतम् परन्तु एतत् सत्यं तार्किकमतं सर्वैरपि निराक्रियते सर्वैरपि वेदान्तिभिः तार्किकमतं निराक्रियते परन्तु तर्कमतं तर्कशास्त्रं सर्वेणापि प्रीत्या अधीयते इदं विचित्रं तर्कं ये खण्डयन्ति तेऽपि सश्रद्धम् अध्ययनं कुर्वन्ति तत्र आग्रहपूर्वकम् अध्ययनं कुर्वन्ति यथा स्वापत्यं लालयन्ति तद्वत् तर्कशास्त्रं मीमांसाशास्त्रञ्च स्वा अपत्यतुल्यतया तस्य शास्त्रस्य पोषणं कुर्वन्ति परन्तु साकं तस्य निराकरणमपि कुर्वन्ति तत्र इदं तत्र औचित्यं तत्र अस्माकं गृहे अपत्यमस्ति तस्य अपत्यस्य ताडनं वयं कुर्मः निन्दामपि वयं कुर्मः परन्तु प्रातिवेशिकः अन्यगृहे वर्तमानः सः अस्माकम् अपत्यं नैव स्पृशेत् सः न निन्देत् न ताडयेत् ताडयेत् चेत् तमेव ताडयामः यथा अपत्यं स्वापत्यम् अन्यताडितं वारयामः अन्यनिन्दितं तिरस्कुर्मः तद्वत् इदं तर्कशास्त्रं यद्यपि परापत्यमपि स्वापत्यमिव मन्यमानः अन्यैरिति निराक्रियते वयं नैव सहामहे अस्माभिः खण्डते चेत् अन्येन निराकरणमपि कृतं ये भवताम् अधिकाराः तत्र नास्ति निराकरणे वयं तु निराकर्ताः भवेम इति स्वापत्यतुल्यतया यत् पोषणं क्रियते इदपि इदमपि शास्त्रस्य जीवने जीवातुत्वे इदमेव निदर्शनम् अतः तर्कशास्त्रस्य सशब्द अध्ययनं प्रवर्तते परन्तु वेदान्तिभिरस्माभिरुच्यते तर्कशास्त्रम् अधीयते चेत् सः जम्बूकः भवति इत्यपि महाभारतेषु यत् कथ्यते तदं परन्तु तस्य अध्ययनं वयं कुर्मः अध्ययनकरणवेलायां तत्र अस्माकं ज्ञानमस्ति इदं समीचीनं न इदं समीचीनं न इदं महापत्यं नहि इदं दस्वापत्यम् इति ज्ञातुमिव ज्ञात्वैव वयम् अध्ययनं कुर्मः एवं तत्रापि महद्दीर्घवत्वा उत्सवपरिमण्डलाभ्याम् इति अधिकरणस्य अध्ययनार्थं समग्रतर्कशास्त्रस्य आवश्यकता अस्ति तर्कशास्त्र अध्ययनं क्रियते चेदेव अस्य अधिकरणस्य स्वारस्यम् अनुभवितुं शक्यते अतः निराकरणार्थं यथा कुक्कुटीसंरक्षणं क्रियते कुतः चेत् कुक्कुटी भक्षयितारः भक्षणे एव तेषां नैर्मल्यं न तु कुक्कुटी पोषणे तेषां नैर्मल्यं नास्ति एवं तर्कस्य अध्ययने अस्माकं नैर्मल्यं कुत्र इत्येतत् अत्र वैशेषिकाधिकरणे तस्य उपयोगः भवति इति वयम् अध्ययनं तत्र कुर्मः अतः विस्तृतम् एतत् अधिकरणं विस्तृतमपि एतत् अधिकरणं तत्र संक्षिप्ततया अत्र अनुवादं च कुरुः तत्र परिमाणकार्यकारणभावे अत्र विप्रतिपत्तिः तत्र त्रिणुकपरिमाणम् आरभ्य अवयपि अध्यापयपर्यन्तं कार्यपरिमाणस्य कारणपरिमाणस्य च कार्यकारणभावः अङ्गीक्रियते परन्तु
त्रिणुक परिमाणे त्रिणुक परिमाणे च अयम नियमः त्यज्यते कुतः यत् पक्षपातः किं निबन्धनः वैषम्यं कुतः यदि वा सर्वत्रापि परिमाणं कारणम् इत्युच्यते न चेत् मध्ये त्यागे किं बीजं कारणं किमिति चेत् अन्यत् कारणं निरूपयति संज्ञया प्रत्ययेन च वा परिमाणं जायते इति वैरूप्यं कुतः वैरूप्यं किं निमित्तं नाम तार्किकाः तर्कबुद्धेयो कथयन्ति तेषां प्रमाणम् अन्यत् नास्ति युक्तिरेव तेषां प्रमाणं पूर्वाचार्याणां वाक्यं वा तेषां प्रमाणं तत् अन्यत् अपौरुषेयवेदवाक्यं प्रमाणं तेषां नास्ति अतः बुद्ध्या यत् वदन्ति ततोपि बुद्धिमत्तरैः खण्डयितुं शक्यते अतः तैरुक्तं न ग्राह्य तैरुक्तं इदं तु अयुक्तमेव तैर् वेदस्य पौरुषेयत्वं कथ्यते ईश्वरेण वेदः निर्मीयते इत्येव कथ्यते वेदान्तिभिः अन्यैः एकैरपि वेदस्य पौरुषेयत्वं न स्वीक्रियते अपौरुषेयत्वमेव स्वीक्रियते तार्किकैः पुरुषनिमित्तत्वं यत् उक्तम् अन्योन्याश्रयादिदोषग्रस्तत्वात् तद् अङ्गीकर्तुं न शक्यते तत् त्याज्यमेव परन्तु बुद्ध्या युक्त्या यत् निराक्रियते बुद्ध्या यत् उच्यते तत् अनया मीमांसया अनेन मीमांसाशास्त्रेण सविस्तृतं निराकर्तुम् इदम् अधिकरणं प्रवृत्तम् अस्य अधिकरणस्य विषये महती चर्चा जाता महान् विमर्शः जातः परन्तु विमर्शे क्रियमाणे अपि अन्येपि विचाराः तत्र सन्ति अतः एतादृश्याः गोष्ठ्याः निरन्तरं प्रवर्तन्ता इति वयम् आशास्मे अस्माकं परिमलग्रामे एते शास्त्रिणां विद्वांसः पण्डिताः आगच्छन्ति स्म पुनः पुनः आह्वानं कुर्मः प्रतिवर्षं भवन्तः आगच्छन्ति चेत् सा गोष्ठी समीचीना भवति आगामिदिवसे आगच्छन्ति इति सचिति परन्तु एकः क्लेशः मद्रास्तः आगन्तव्यं भवति इति महान् सन्तोषः शास्त्रस्य पुरस्कारः अत्र भवति विद्यार्थिनः सन्ति विद्वांसस्सन्ति श्लोकेन काव्येन स्वागतकर्तारः एतादृशाः विद्वांसः सन्ति वेदान्तिनः सन्ति अतः सर्वेषां विदुषां सर्वेषां विद्यार्थिनां च श्रेयः भवतु इयं संस्कृतपाठशाला समृद्ध्यताम् अभिवर्धताम् इति भगवतः पुरस्तात् प्रार्थयामि एतादृश्यः संस्थाः अभिवर्धन्ताम् इयं विद्वांसोऽपि पुष्टाः भवन्तु विशिष्य च तैः औचित्येन इदम् उक्तम् अत्र अस्यां सभायां महान्तः विद्वांसः समागताः ते तर्कशास्त्रस्य प्रक्रियां खण्डितवन्तः इति श्रुत्वा छात्राणाम् एतादृशं चिन्तनं मा भूत् यत् तर्कशास्त्रं व्यर्थम् तस्मात् इतः परं तत् नाध्येतव्यं विद्वांसः खण्डयन्ति इति चिन्तनम् आभूत् इत्यर्थं श्रीचरणैः तस्य कीदृशं तत् पोषणं विद्वद्विक्रियते ये खण्डयन्ति ते कथं पोषयन्ति इत्येतत् तैः प्रतिपादितं तेभ्यः अनन्तकोटिः नमस्काराः विधीयते इदानीं वाक्यार्थं प्रस्तुतवन्तः विचिराचार्याः सम्मान्यतामपि श्रीचरणाः निरुध्यन्ते
चिरकालं विचारयितुं शक्यमासीत् परन्तु श्रीचरणानामपि अल्पे काले ते कथञ्चित् कार्यान्तरव्यक्तित्वेपि मध्ये अस्माकं पुरतः उपविश्य अनुग्रहं कृतवन्तः तावानेव समयः आसीत् एतेषामपि आचार्याणां गन्तव्यमस्ति ग्रामं प्रति गन्तव्यम् एवञ्च अयं कालः समापनीयः अस्मिन् काले समापनीयमिति अनुगतमिति अयं कार्यक्रमः इदानीं समाप्तिं प्राप्नोति तत्र धन्यवादः विदीर्यन् धन्यवादः विदीर्यते आचार्याणां कृते ये अत्र वैशेषिकनिराकरणाय अधिकरणं प्रस्तुतवन्तः यद्यपि तत्र परमाणुवादनिराकरणम् इति तु अन्यत्र ग्रन्थेषु अद्वैतग्रन्थेषु वर्तते अन्यत्रापि वर्तते परन्तु तेषां सम्प्रदाये ये ग्रन्थाः तत्र विद्यमानाः अनेके विशेषांशाः अस्माभिः अवगताः इति तेभ्यः पुनः पुनः धन्यवादाः प्रकाश्यन्ते एवम् अस्माकं भट्टाचार्याः अपि पूर्वमेव आगत्य अनेकधा ते विचारविशेषान् प्रस्तुतवन्तः समीपकाले आगत्य विशेषपदार्थविषये तैः विचारः प्रस्तुतः सः अस्माभिः आन्लैन् यूट्यूब् मध्ये निक्षिप्तश्च वर्तते बहुभिः दृष्टश्च वर्तते एवं पुनरपि ते अत्यन्त अस्माकम् उपरि स्नेहवशात् तत्र समागताः उपविष्टाः यद्यपि तत्र चर्चां कर्तुम् उपरि कोटिक्रमान् सम्पाद्य विचारे प्रवेष्टुम् अवकाशो न लब्धः यद्यपि तथापि ते अत्र समागत्य उपविष्टाः इति एतदर्थं तेभ्यः अपि पुनः धन्यवादाः प्रकाश्यन्ते गुरुजनानामपि धन्यवादाः प्रकाश्यन्ते विशिष्य श्रीधरोपाध्याय महाभागाः ते एव अस्य कार्यक्रमस्य वस्तुतः समायोजकाः इति वक्तव्यम् समक्षं कृत्वा तेषाम् अनुज्ञां प्राप्य एतादृशकार्यक्रमस्य निर्वाहं समायोजनाय अत्यन्तम् उत्साहेन ते अस्मान् प्रवर्तितवन्तः प्रचोदितवन्तः इति तेभ्योपि धन्यवादाः विधीयन्ते सर्वस्य अस्य कार्यक्रमस्य ये परम्परया एव साक्षात् मम प्रयोजकाः तेभ्यः सर्वेभ्योपि धन्यवादान् समर्प्य विरमामः शान्ति
ها
ಇನ್ನೂ ರೆಕಾರ್ಡಿಂಗ್ ಆಗ್ತದ್ಯಾ ನನಗೆ ಆಗಲೇ ಇದರಲ್ಲಿ ಕನಿಷ್ಠ ಮಾಡಿಲ್ಲ ಆಗಲೇ ವೈಫೈ ಇಲ್ಲ ಹೇಳಬೇಕು ಸದ್ಯ ಅಲ್ಲಿ ಇಲ್ಲ ಆಗಲೇ ಹಾಕಿದ್ದು ಇದೇನು ಅದೇನು ಇದೇನು ಸ್ವಾಮಿ ನಮ್ಮ ನಮಗೆ ಸ್ವಾಮಿ ಗೊತ್ತು ಮಾಡಿ ಮಾಡಬಾರ್ದು ಅಲ್ಲಿ ನೆಕ್ಸ್ಟ್ ಅಲ್ಲಿ ರಾತ್ರಿ ಪೂಜೆ ಅಲ್ಲ ಹೌದು ರಾತ್ರಿ ಪೂಜೆ ಅಲ್ಲ ಈಗ ಇದೆ ವೈಷ್ಣವ್ ಹೋಗ್ಬೇಕು ಅಲ್ಲಿ ಇದೆ ಭಜನೆ ಯಾವಾಗ ಭಜನೆ ಆರು ಭಜನೆ ಐದು ಮಕ್ಕಳು ಆರು ಮಕ್ಕಳು ಅಂದರೆ ಖಂಡಿತ ಪ್ರವಚನ ಆರು ಮಕ್ಕಳು ಏಳು ಮಕ್ಕಳು ಸ್ವಾಮಿ ಒಂದು ವಾರಲ್ಲಿ ಅದು ಸುತ್ತಮುತ್ತ ಒಂದೊಂದು ಕಡೆ ಬರ್ತಾರ